बොझගangයang පබත වක්ග himමවත සang සාය himමවන්තම් भক্ষවේ पर्वतराजानन्निस्साय नागाकायं वड्ढयन्ति बलं गाहयन्ति ते कायं वढित्वा बलं गाहित्वा कुसुभ्ये अवतरन्ति कुसुभ्ये ओतरित्वा महासुभ्ये अवतरन्ति महासौभ्ये ओतरित्वा कुन्नदियो अवतरन्ति उन्नदियो ओतरित्वा महानदियो अवतरन्ति महानदियो ओतरित्वा महासमुद्रं सागरं अवतरन्ति ते तथमहान्तङ्गे वेपुल्लत्तं कायेन वे एवमेव ख भिक्खवे भिक्कुशीलं निःसाय शीले पतिष्ठाय बझंग भाාව तो ස्य बොजझගේ බहলি कर मහන්තතංवे පල්ලතම්पापुনাතිधම්মেසුথच भखව भुसीලङ නිසාयसीले පतिठाए ස्य बොजझගේ भाාව तो ස्य बොजझঙ্গ බहলি करතු මහන්තත්තංවේපුුල් ලත්තම්පාපුණති ධම්මසු ඉදभිক্ষවේ भක්කු සති සම්බොජ්ජංගම්භාවති විවේක නිස්සිතන් විරාගනිස්සිතන් නිරෝධ නිස්සිතන් ගොස්සග පරිනම ධම්ම විචය සම්බොජජංගම්භාවති विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वोत्सर्गपरिणामी वीर्यसम्भोजङ्गं भावेथि विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वोत्सर्गपरिणामी प्रीतिसम्भोजङ्गं भावेथे विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वोत्सर्गपरिणामी පdhi සබජගම්भाති विवेක ත विරග निත निरोෝध निस्थත සග පරිणම සमाध සබझගම්भाveති විवेක नि्यත विරග निस्थත निरोෝध निත සග පරිणම उपखा සබझගම්भाveති विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि एवं खो भिक्खवे भिक्कुशीलं निःसाय शीले पतिष्ठाय सप्त भोज्यङ्गे भावन्तु सप्तभुज्यङ्गे बहुलीकुरुतु महान्तत्तं विपुल्लत्तं पापुनाति धम्मे सूति සාथ සयथापिभिखවේ අයංकाය आහරठिතිको आहाරම් පටචච तिठති අනහරනෝතිठති ඒවවख भिखවේ पञ्चनिवर्णा आहारितिका आहारं पठि च तिष्ठन्ति अनाहारानु तिष्ठन्ति क्वचभिघवे आहारोऽनुपन्नस् वा कामाच्छन्दस्य उत्पादाय उत्पन्नस्वा कामच्छन्दस् का भीयो भावाय वैपुलाय අතිभිखවේ सुभනමිතං තथ අයනිසෝ මනසිකාර බහුලිකරු අයමහාරු අනුපපන්නස්සවා කාමචන්දස උපපාදාය උපපනස්සවා කාමछන්දසभියෝ भाාවාය වේපුुල්ලාය පෝචभිক্ষවේ आहारो अनुपन्नस्व व्यापादस उत्पादाय उत्पन्नस् वा भीयो भावाय वैपुलाय अत्थिभिः वैपटिघनिमित्तं तथ अयो निशो मनसिकारबाहुलीकारो अयमाहारो अनुपन्नस् वा व्यापादश उत्पादाय उपन्नस् वा भीयो भावाय वेपुल्लाय कोच भिक्खवे आहारो अनुपन्नस् वाथिन मि उपादाय उप्पन्नस् वाथिन मि दस्य भावाय वेपुल्लाय अथि भिक्खवे अरतितन्दिविजम्भिका भत्तसम्मदो चेतशुलीनतङ् तथ अयो निशो मनसि कारबहुलीकारो अयमाहारोऽनुपन्नस् वाथीनमिद्धस्य उत्पादाय उत्पन्नस् वाथीनमिद्धस्य भीयो भावाय वैपुलाय अथिभिक्खवे आहारोऽनुपन्नस् वा उद्ध कुक्कुचस् उत्पादाय उत्पन्नस् वा उद्ध कुक्कुच्चस्स भियो भावाय वे पुलाय अथि भिक्खवे एतसो औपसमो अयोनिसो मनसिकार बहुलीकारो अयमाहारो अनुपन्नास्वा उद्ध च कुक्कुचस् उत्पादाय उत्पन्नस् वा उद्ध च कुक्कुचस्य भावाय वे पुलाय कोच भिक्खवे आहारो अनुपन्नाय वा विचिकित्साय उत्पादाय उप्पन्नाय वा विचिकिच्छाय भीयो भावाय वेपुल्लाय अथि भिक्खवे विचिकिच्छा धम्मा तत् अयोनिसो मनसिकार मनस्कार बाहुलिकारो अयमाहारो अनुपन्नाय वा विचिकिच्छाय उप्पादाय उप्पन्नाय वा विचिकिच्छाय भीयो भावाय वेपुल्लाय ते यथापि भिक्खवे अयङ्कायो आहारट्ठितिको आहारं पठित्य तिष्ठति अनाहारो नु तिष्ठति एवमेव खो भिक्खवे इमे पञ्चनिवर्ण आहाराठितिक आहारं पठित्य तिष्ठन्ति अनाहार नो तिष्ठन्ति से यथापि भिक्खवे अयङ्कायो आहाराटितिको आहारं पठि च अनाहारो नो तिष्ठति एवमेव खो भिक्खवे सप्तबोजङ्ग आहारा आहारं पठि तिष्ठन्ति अनाहारा नो तिष्ठन्ति ओच भिक्खवे आहारो अनुपन्नस्य वा सति सम्भोज्यङ्गस्य उत्पादाय उत्पन्नस्य वा सति सम्भोज्यङ्गस्य भावनाय पारिपूर्या अथिभिक्वे सति सम्भोज्यङ्गठनीया धम्मा तथ्यो निशो अयमाहारो अनुपन्नस्व सति शम्भोज्यङ्गस्य उत्पादाय उत्पन्नस्व सति शम्भोज्यङ्गस्य भावनाय परिपूर्या कोच भिक्खवे आहारो अनुपन्नस् वा धर्मविचय सम्भोज्यङ्गस्य उत्पादाय උපनස්සවා धम्ම विचे සම්බෝजධග ප්පනස්සවා धම්্ම विचे සම්බෝජගස්्य भाාවणයपाාරිपूරिया අथिभිखවී උසලා කුසලා धम्্මා සාवाज්‍යානवाज්‍යා धම්্මා ही නपනතා धම්্මා කන්නසवक््य සප්පටි भाාග धම්্මා තथයෝනිසෝමනසිකාර බहුලිකාරු, अयमाहारो अनुपन्नस्व वा धर्मविच शम्भोज्यङ्गास्य उत्पादाय उत्पन्नस् वा धर्म विच शम्भोज्यङ्गास्य भावनाय पारिपूर्याच भिक्खवे आहारो अनुपन्नस् वा वीर्यम्भोज्यङ्गास्य उत्पादाय उत्पन्नस् वा भावनाय पारिपूर्या अथिभिक्खवे आरम्भधातु निकमधातु पराक्रमधातु तत्तयोनिशो मनसिकारबाहुलीकारो अयमाहारो अनुपन्नस् वा वीर्यसाम्भुज्यङ्गस्य උප්පන්නස්සවාවිරිය සම්බෝජ්ජංගස්සභාවනය පාරිපූරයා කෝචභික්කවේ ආහාරෝ අනුපපන්නස්සවා පීති සම්බෝජ්ජංගස්ස උප්පාදායේ උප්පන්නස්සවා පීති සම්බෝජ්ජගස්සභාවනය පාරිපූරයා අතිභික්කවේ පීති සබොජ්ජංගට්ඨානिया धම්මා තත්थයෝනිසෝ මනසිකාර භවුලකාරු අයමහාරු අනුපපන්නස්සවා පීති සම්බොජ්ජංගස්ස උප්පාදායේ උප්පනස්සවා පීති සම්බෝජ්ජංගස්ස භාවනය පාරිපූරිය පෝචභික්ক্ষවේ आहारो अनुपन्नस्य वा पश्चाद्धि सम्भोज्यङ्गस्य उत्पादाय उत्पन्नस्य वा पश्चाद्धि भावनाय परिपूर्या अथभिक् विकाय चित्तपश्चाद्धि तथ योनिशो අයමහරු අනුපන්නසවා පස್ಧಿ සබෝ්ජංගಸಉපපදායේ ಉපපන්නසවා පසද್ಧಿ සම්බෝජජංගಸභාවනය පාරිපුूරಯ කෝචभිखವආරු අනුපන්නසවා සමාधಿ සබ්ජංගಸවපපදායේ. उत्पन्नस्य समाधि सम्भोज्यङ्गस्य भावनाय पारिपूर्या अथिभिक्वे समथनिमित्तम् अव्यगनिमित्तं तथ्योनिशो मनसि कारबौलीकारु समाधि पන්නසवा समाधि सබोज्ජග सभावनाय पाරිपूरिया कोटभिखවේ आहाර अनुපන්නසवा උपේखा सබोज්झගස उපාදායේ උपන්නසवा उपेखा सබोज्ජංග सभावनाय पाාරිपूरिया අथिभिखවේ උपේखा සබोජංගठනिया धම්මා තथයෝනිෝමනසිකාර බෞලිකාරු අයමහාරු අනුපපන්නස්සවා උपේखा සබෝ්ජංගස්ස උපාදාය උප්පන්නස්्यවා උपේखा සබෝ්ජගසභාවනය පාරිपूරಯ සය थापි भිखවේ अयंकायो आहाराठितिको आहारं पठि तिष्ठति अनाहारो नो तिष्ठते एवमेव भिक्खवे इमे सप्त भोज्यङ्गा आहारं पठि तिष्ठन्ति अनाहारा नो तिष्ठन्ति ते ස यෙතෙ भිखවේ भිකු සීල සම්පන්නා සමධ සම්පන්නා ප්ඥා සම්පන්න විමුති සම්පන්නා විමුති ඥාන දස්සන සම්පන්න දස්ස නම්පාම්भිखවේ ඒ සම්भික්ක නම්බවකාරං වදාමි नම්पाහम भिखව ते संभिको නंभहुकारරङ වदामीि උपसංकම නම්पाහම් भिखව ते संभिक्को නंभहुकारङ වदामी පरपाාස නම්पाහම් भिखවේ ते संभिक्को නंभहुकारङ වदामी अनुस्थतिं පහම් भिखවේ ဧ ਸੰ ভিক্ষो नं बहुकारं वदामि अनुपब्बज्जं प 함 भिक्खवे ဧ ਸੰ ভিক্ষो नं बहुकारं वदामि तंकिस्स हेतु तथा रूपानं भिक्खवे भिक्खू न ဓမ္မံ सुत्वा द्वयेन रूपकाट् ठो विहरति आय रूपकासेन च चित्त रूपकासेन च

सति शम्भुज्झङ्गौ तस्मिन् समये तस्य भिक्खुनो नो आरब्धो ते सति शम्भुजङ्गं यस्मिन् समये भिक्खु भावे ते सति शम्भुजङ्गो तस्मिन् समये भिक्खुनो भावना परिपूरिं गच्छति सो तथा सतो विहरन्तु धම්මම් ප්ഞාය පවි්චිනති පවිචරති පරිවීමන්සමා පज්‍ය्यති යස්මින් සමයේ भිखව भකुතතා සතු විहරන්තු තන්धම්ම ප්ඥාය පවිචනති පවිචරති පරිවමන්සමා පज්‍ය्यති धම්මවිचे සम्බोजජගු තස්මින් සමයේ तस्य भिक्नु होति ती धर्मविचे यस्मिन् समये भिक्कु भावेते धम्म विचे तस्मिन् समये तस्य भिक्खुनो भावना परिपूरिं गच्छति तस्य तं धम्मं पञ्ञाय पविचनतु पविचरतु රිी माසमा පජතු ආराधං होතිവරිය अසलेන jaसමन समයේ भिखවේ भिकनතधම්मा පഞय පविचනत පවිචරत පරිव मानසमा පජතු ආराधං होතිवරिय අසलेන वीर्यसम्भोज्यङ्गो तस्मिन् समये भिक्नु आराधोती वीर्यसम्भोज्यङ्गं यस्मिन् समये भिक्खु भावेति वीर्यसम्भुज्यङ्गो तस्मिन् समये भिक् नु भावना परिपूरिं गच्छति आराध्यवीर्यस्य उपद्यति प्रीतिनिरामिषा yasmin samaye bhikkhave bhikkhuno araddavirya saupajjati pīti niramisa pīti sambojjanggo tasmim no samaye bhikkhuno araddho hoti pīti sambojjangang yasmin samaye bhikkhu bhavete pīti sambojjanggo tasmim samaye bhikkhuno bhavana paripuring पीतिमाना स कायोपिपास सम्भति चित्तंपिपास सम्भति यास्मिन समय भिखवे भिकणों पीतिमाना स कायपिपास सम्भति चित्तमपिपास सभतिपासा्धि सबोजझंगो तस्मिन समय भिकुणु आरादध होती पास सबोज झगांग यास्मीिन समय भिु भावितीपासाद्धि सबोजझंगो तास्मीन समय भिकुन भावना पारिपूरंग अच्चतीपासद्ध काया स सुुकांग होती सुखिनों चित्तन समाध्ययती यासमीिन समय भिखवे भिकुුණ පස్्यකාಯස सुుखిनो चिতතන් समाधయති समाधिసබझঙ্গ తස්මन समයේ भिकුණ ආරදध होती समाधिసබोजझగङ याස්මन समයේ भिकु भाාවති समाधि सम्බोजझঙ্গ තස්මन समයේ भिकुුණ භාවनापाරිपूరి ගक्षති सो तथा समाहित चित्त साधुक अजुपेक्षित होते यस्मिन् समये भिक्खवे भिक्खु तथा समाहित चित्त साधुक अजुपेक्षित होते उपेक्षा संबुजंगो तस्मिन् समये भिक्खुनो आरद्धो उपेखा सम्बोज झंगङ यस्මन समय भिकु भाविती उपेखा सम्बोज् जंगो तस्මन समय भिकुन भावना पाරිपूरिगाक्षती ඒवं भाविते सुुख भिखව සत सुुबोज झंग ස ඒवं බहुල කतेसු ස පला සत्ताනි සංसा पाටිකංखा පथම ස्य පला සत्ताනි සංसा ठेवधම්ම पाටිගच्च අnyaං ආරधेती නෝचे दिठेवधම්ම पाටිගच्च අnyaං ආරधेती අथमाරण කාले අnyaङ ආරधेथी, नो चेदिट्टेव धम्मे पटिगच्छ अन्यम् आराध्येते नो चे मरणकाले अन्यम् आराध्येते अथ पञ्चान्नं औरम्भाज्यानां संयोजनानां परीक्षया अन्तरा परिणिबायीहुते नो धम्मे पटिगच्छ अन्यम् आराधेते नोचे மරणකාले अnya आराधती नोचपा कोरा भाග सयोजनाනमपाරිख अन्तरापाරිण බයි होतीਅpan कोभाගන सयोजनाනमपाරිख उපचपाරිण බයි होती नो चे दिठ्थेव धम्मे पटि गच्छ अञ्ञं आराधेते नो चे मरणकाले अञ्ञं आराधेते नो चे पञ्चन्नं ओरामभागया न संयोजनानाम परिखया अन्तरा परिनिब्बाये होतें नो चे पञ्चन्नं ओरामभागया न संयोजनानाम परिखया उपहचचपारिने बाई होती अथपांचान और अंभागियान सयोजनानामपाखया असंखरपारिने बाई होती नोचेदी ठेवधम्मे पाटिगाच्च अन्यङ आराधेती Noce marana kale anyam aradheti, Noce panchannam oram bhagyanam sangyo parikkhaya Antara parinibbahi hoti, Noce panchannam oram bhagyanam sangyo parikkhaya parikhaya, Upahaccha parinibbahi hoti, नचेपांच ओරमभाගਆන सయजनाනमपाරිखया असංखර පරිण බයි होतीਅपांच ओරभाගियाන सयोजनाනमपाරිखया ससखරपाण බයි होती नचेदठेवधम्ම पाටගच अnya आराधिਤ नोचे मरण काले अन्न आराधे नोचे पंचांग्या्या संयोजना परीक्षया अंतरा परीनीय होती नोचे पंचांग्या्या संयोजना परीक्षया उपहा परिबायी होती नोचे चे पञ्चनं औरं भाग्यानं संयोगननाम परिच्छया असङ्खार परिनिब्बाई होती नो चे पञ्चनं औरं भाग्यानं संयोगननाम परिच्छया सङ्खार परिनिब्बाई होति अत पञ्चनं औरं भाग्यानं संयोगननाम परिच्छया බද्දන් සත होති අකනෙ ठගමී ඒවම් भाविते सुुख भිखවේ ස සुබෝජ්ජගේ සු ඒවම් බहුලි කते සු इම ස्य පල සත්තා න සංසාපාටිකංखाති වथ සතං एकं समयं आयस्म सारिपुत्रौ सावथ्यं विहरति जेतवने अनाथपिण्डिकस्य आरामि तत्र खो आयस्म सारिपुत्रो भिक्कु आमन्ते आवसो भिक्खवती आउसो ति खो ते भिक्कु आयस्म तु सारिपुत्रस्य पच आयस्मा सारी पुत्तो एतदेवोचे सत्तिमे आउसु बोझंगा कतमे सत्ते सति संबोझंगो धम्म विचे संबोझंगो वीर्य संबोझंगो समाधि संबोझंगो upखा සmboොජගති இක අසබොජanga இang a namboොජගang yන yන बොජගේනකखाම पබන්න सy weerරතු තනතෙන බොජන්ගේන पන්න सy weerම Y yene bojang gene akan kami majantikan sama yang wirreitungtinatine bojang gene majantikan sama yang wirami Y yene bojang gene akan kami say sama yang wiritutinatine bojang gene say sama yang wirami साति सबोज्झंगो इतिचे में आसो होती अपमानोती में होती सुुसमाराद्धति में होती तिठंतंति्ठतिति पजानामी सचेपी में छवती इध पचचया में चावतिति पजानामी उपेखा सम्बोज्झंगो इतिचे में आवसो होती अपमानोति मे होती सुसमाराब्धोति मे होती तिष्ठन्तं तिष्ठतीति पजानामि स चेपि मे चवति इदप्पाचया मे चवतीति पजानामि से यथापि आसु रञ्जो वा वा नानार නुසනදුुස කරंडකෝ पරු අස සයannya දේව दुසයුග ආකखෙය පබන්න සමයම් පාරපිතු තන්ත දේව दुසයගම් පබ්බන්න සමයම් පාරුපෙයේ යannya දේවदुසයුග ආකංखෙය මජතිකන් සමයම් පාරපිතු තන්ත දේව दुසයුගම් මජන්තිකන් සමයම් පාරපෙයේ යഞ දේව දුुසයොග ආකංखෙය සයන්න සමයම් පාරපිතුන් තන්තදේව දුुසයුග සයන්න සමයම් පාරපෙයේ ඒව මේවखෝහං අසු ഇම ස සතන්නම්भෝජගන Yena Yena Bhojja Gena Akang Khaami Pubhanna Sama Yang Viharithun Tena Tena Bhojja Gena Pubhanna Sama Yang Viharami Yena Yena Bhojja Gena Akang Khaami Majjan Thika Samaya Viharithun Tena Tena Bhojja Gena Majjan Thika येन येन भोज्यङ्गेन आकाङ्खामि सा य समयं विहरितुं तेन तेन भोज्यङ्गेन सा यन् समयं विहरामि सति संभोज्यङ्गो इति चे मे आवसो होति अपमानोति मे होति सुसमाराधोति मे होति इठන්තන්ति्ठतिति पजाනාमीි सचेපि में චවति इध පच්චය में චවतिति පजानाමි උपේखा सम्බोझංंगो इතිचे में අවसो होती අපमाනोති में होती सुුसමාरादधति में होती ති्ठන්තන්ति्ठतिति पजाනාමि चපිම චවති ඉध ප්චයාම චවतीති පජනමිති भख සුතං අතක අ्यතර भික්කු යන भाගවා තනුපසංකමි एकमन्त कोसो भिक्खु भगवन्तं एतदवोचे भोजङ्गा बोज्जङ्गाति भन्ते एतावतानु खु भन्ते बोज्जङ्गाति उच्छन्ति ते बोधाय संवर्तन्तीति खु भिक्खु तस्मा बोज्जङ्गाति उच्छन्ते इद भिक्खु सा සබජගම්भाාවත विवेකනසිත विරගනසිතන් निरोෝධනस्थතග සञपाරිणම upपේखा සබජගම්भाාවති विवेකනस्थත विරගනසිතන් निरोෝධනතගසගपाරිणමिङ ම සබෝ්ජන්ගේ භාවයතුකාමාසවාපिචිතං විमु्චती भවාසවාපिචිතං විमु्චति අවිज්‍යාසවාපिචितතං විमुච्චति විමුताස්මंग විමුත්තමි තිඥානං होती किීना जाति වසිතම්්‍රह्මචරियන් කතකරනියන් न परङ्गित्तत्तायाति प्रजानाति बोधाय संवर्तन्तीति तस्मा भिखु तस्माद् भुज्यङ्गातिभुचन्तीति कुण्डलीयसूत्रम् एकं समयं भगवा साकेते विहरति अञ्जनवने मिगदाये। अथ खो कुण्डलीयो परिभाजको येन भगवा तेनुपसङ्कमी उपशङ्कमित्वा भगवता शाद्धिं सम्मोदे सम्मोदनीयं कथं सारहनीयं वीतिसारयित्वा एकमन्तान्निषेदे एकमन्तानिषिन्नो खो कुण्डलियो परिभाजको भगवन्तं एतदवोचे अहमस्मि भोगौतमः आरामनिषादि परिशावचरु तस्समह्यं भोगौतमः पश्चा होति අරමෙන් අරමං උයනෙන් උයනං අනුචංකමමි අනुවිචරමි සතथ्य පස්සාමි ඒේ සමන බ්‍රराহ्මණ ඉතිवाදපමොखනි සංසංanceेව කथංකथෙන්ත උපරම්භානි සංසංanceे බවම්පනගෝතමो किमाනි සංසෝවිීරතිති विद्याविमुक्तिफलानि संशोखो कुण्डलीये तथा गतो विहरतीति पनभो गौतमे धम्मा भाविता बाहुलिकथा विद्याविमुक्तिं परिपूरयन्तीति सप्तखो कुण्डलीये भोज्यङ्गा भाविता बाहुलि कथा विद्या विमुक्ति परिपूरती कतमे पन भोगोतम धम्मा भाविता बहुली कथा सत्य भुज परिपूरिती थी चारुख कुंडली सती पठ्ठा बहुली कथा सत्य भुझे परिपूरिती කතම भෝගෝතම धම්ම भाාවිත බවුලි කතා චත්තරු සතිප්ठाන පරිपूරන්තිති තිනිखොකුන්ඩලියේ සුචරිතාने भाාවිතන බවුලි කතාන චත්තර සතිප්ठाන පරිपूරතිති කතම පනभෝගෝතම දම්මා භාවිත බහුලිකතා තිනි සුචරිතානි පරිපුूරෙන්තිති ඉන්ද්‍රිය සංවරক্ষ කුণ্ඩලිය භාවිත බহুුලි කතෝ තිනි සචරිතානි පරිපුूරතිති කතම් භාවිතෝචකුণ্ඩලිය इंड සංवर कथම්බौली कतोतीని सुचरिताని पाරිपूरीति इध कुंडල भकुचखुनार පදිवा මनाපන්න भिज्यति ना बहाන්සती नेराගङජනति ता्य ठिित चकाය होती ठितांचितितం आजाता सुుसान ठిितङ, सुविमुक्तञ्चखुनाखोपनेवं दिश्वा अमनापन्नमङ्कुहोति अपतिथेन चित्तो आदीन मनसो अव्यापन्न चेतसो तस्य टिथो च कायो हो तिष्ठितञ्चित्तम् अज्जत्तं सुसण्ठितं सुविमुक्तम् නच පරංකුण්ඩලියේ भක්කුසෝතින සද්ධංසුත්වා ගනීන ගන්ධංගයි ජවහएර සංසාහි කායන පෝටබම් පुසිवा මනසාධම්මං විඤ්ඥාය මනපන්නා भिज්්‍යතින බिහන්සති නෙරගංජනීති तस्य टिथो चकायो होति टितञ्चित्तम् अजत्तं सुसण्ठितं सुविमुत्तं मनसा खोपनेव धम्मं विज्ञाय अमनापन्नमङ्कुहोति अपतिथेन चित्तो आदीन मनसो चेतसो चेतसु तस्य टिथोचकायो होति ठितञ्चित्तम् अजत्तं सुषण्ठितं सुविमुक्तं यतोखोकुण्डलिये भिक्षुनो चखुन रूपं दिश्वामनापमनापेषु रूपेषु ठितो च कायो हो तिष्ठितञ्चित्तम् सोतेन शब्दं श्रुत्वा घानेन गन्धं गायित्वा जिह्वाय रसंसायित्वा कायेन फुट्टब्बं पुषित्वा मनसा धम्मङ्विज्ञाय मनापमनापेषु धम्मेषु ठितो च कायोः तिष्ठितं चित्तम् अध्यतं सुषण्ठितं सुविमुक्तम् एवं भावितो खोकुण्डलिये ඉදිය සංවරු ඒවාම් බවලි කතුು තිනි සుචරිතාని පරිපුుරతති පथంභාविතාనిచකුంඩලිය తනි සుචරිතාని කथం බවල කතාని චත්తර සති පठని පරිපුుරಂతి ಇधකంඩලිය भिक्ुकायदुच्चरितं पहाय काय सुचरितं भावेथे वचिदुच्चरितं पहाय वचि सुचरितं मनो मनोदुच्चरितं पहाय मनो सुचरितं भावेथे एवं भावितानि खो कुण्डलिये तीनि सुचरितानि एवं बहुली कथानि चत्वारि सतिपठानि परिपूरन्ति कथं भाविता च कुण्डलिये चत्वा कथं बौलिकथा सत्यभुजङ्गे परिपूरन्ति इह कुण्डलिये भिक्कुकाये कायानुपश्यबिरति අතාපි සම්පජන සතිमाවිනಯලෝකෙ අभि්‍යදෝමනසං වදනசු හිත දම්මේ सुුधම්මානු පස්ස විරති आතාපි සම්පජන සතිमाවිனைයලෝක අभिජාදෝමනසං ඒවම්භාविතखකුಂ্ಡලිය, साठाना ඒවම් බව කතා ස्य बजझගේ পাරිपूरতিति कथभाविता चेখ कु্ডලිය ස्य बजझග कथම් බවली කता विजජවිමුतिम পাරිपूरंति इधකुণ্ඩල भिक्कु सति सम्भुजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वस्सर्गपरिणामीं उपेखा सम्भुजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामी एवं भाविताखो कुण्डलिये सत्यभुज्यङ्ग एवं बहुलिकथाविद्याविमुक्तिं परिपूरयन्तीति एवं गुप्ते कुण्डलियो परिभाजको भगवन्तङ्गे तदवोचे अभिखन्तं भोगौतमे पानुपेतं शरणं गतन्ति कूटागारसू सैयथापि भिखवेේ पूटाගरासयाकाचिගो පානसीය සබता කूට निන්නා කूට පෝण කूට පभाර ඒව මේवख भिखවේ भिकु स्य बොज्झंगे भाාව तो ස्य बොज्झंगे බहුලි करन्तु නිබ්ාණ න්නෝ होති නි්ාන පోනෝ නිබ්බාන පබ්भाරු පথංච භිক্ষවේ भික්කු සతබොජජගේ භාවෙන්තో සతබොජ්ජගේ බවුලි කරන්තු නිබ්බාන න්නෝති නි්ාන පනෝ නිබ්බාන පබ්भाරු ඉද භිক্ষවේ भික්ු සති සంබොජජංගම් භාවිති विवेकනසිितङ विරාගනසිතන් निරෝධනस्සිතං वසග्यपाරිणමिंग उपේखा සබොज्ජංගම් भाविත विवेකනිस््यත विරාගනසිතන් නිරෝධනस्සිත वසග्यपाරිणමिंग ඒවංख भिखවේ भिकु ස्य बොज्ජගේ භාවත ස्य बො्ජගේ බවලි करරතු Niබන niති niබන போන niබන පभाuති Upපන சang Ikang samaang ayas maचපවාන ayaමचసariputత uసambiang wianti goitami අතක අයස්ම සාරිපුත්ತು සයන්හ සමයම් පටිසල්್ලානವठිතුು ยනයස්ම උපවානු තනුපසංකමි උපසංකමිත්ව ආයස්මත උපවානන සද್ධං සම්मෝදी සම්मෝදනියංකතන්සාරණියංವීතිසාර್ව ඒමන්තනිಿසිදී. एकमन्त निषिन्नुखो आयस्मा सारिपुत्र आयस्मन्तङ्पवनम् उपवानं जाने नुखो आउसो भिक् भिक्कु तं योनिसो मनसिकारा। कारा एवं सुसमाराध पासु विहाराय पाशुविहाराय संवर्तन्तीति जाනयकोऔसाరిත भिु පचangం యනිස මනచका Iවन समाराधම ස्यබජగ පசभियाराय සංවततितिसाసmboोජgangकोऔසभ අरभमानो පජනati चिंच में सुविमुत्तंथीනमिद्धांच में सुसमूहतङ उद्धाचचको कुचांच में सुुपटि विनेतङ आराधधंच में विरियङ අට्टिकात्वा मानचिकारोमी नෝचलीී नंति उपेखा सम्भोजझंगङ आसो भिकु आरभमानो पजानात चित्तांच में सुविमुत्तङ दीनमिद्धं च मे सुसमूहतां उद्धच्च कुकुचञ्च मेषु पठिविनीतम् आराधा च मे वीर्यं अट्टि कत्वा मनसि करोमि नो च लीनन्ति एवं खो समाराध मेंसात बोजजगापासवियाराय सगततितीउपादangसा में, में भखवे बोजजगा भाविता बाौता ... अनपන්න उपजतिनnya तथा ගता सपातभावा अरात सम्म सबुदधස්्यखत मेंसा्यसाति सबोजझंग उपखा सबोजझंग इमेख भिखवेसात बज्झगा भाविता बाह කता, අපන්න උපජති අnyaත්‍රතथाගතසපතු भाාව අරහතු සම සබුද්ධसाथේ दुතිය පපද සතसाති में भිखවේ බෝජංගා භාविතා බවලි කතා अna upa जाanti nya्य suुगन मेंसासा sammbojangपखा सmbojangइ कोभखसा बज भाविताह kata अna upप जाanti nya्यसुगविनati අත වගග පठමෝ ත්‍රදධන හිමවන්තංකායෝ සීළං වත්තම්ambiිකුචකුඩලී කටගරමුපවාන උ්පාදෙ අපේ දේති ජिලාන වක්ගෝ පානසతం සය था පිभික්කවේ ඒකේචි පානාචත්తරු ඉරయපथක පෙන්ති කාलेන ගමනං කාलेන ठනං කාලේන නිසජජං කාලන සියం सतेपाठविंग निसायपाठवियाम पातिठाए एवमेते चत्तार इरियापाथे काप्यती एवमेवख भिखवे भिकुसीला निश्सायसीले पाति्ठाए स्य बोजझंगे भावेती सत बोजझंगे බहुली करती කथंच भिखवे भिक्कुशीलान्निश्चाय शीले पतिष्ठाय सप्त भुज्यङ्गे भावेति सप्त भुज्यङ्गे करोति। इद भिक्खवे भिक्कु सति सम्भुजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वसर्गपरिणामि उपेखा संभुज्यङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामी एवं को भिक्खवे भिक्कुशीला निश्चायशीले पतिष्ठाय सप्त भुज्यङ्गे भावेति सप्तभुज्यङ्गे बहुलीकरोतीति ang सरියස भිකවේ උදය तो ඒතपබගang ඒ tamपබමang यादिද අරणගङ ඒව මේවख भखවේ भकුණ ස namboझගන upපදාය, ඒ தपुබගම ඒ තपुබ්බ නमिතං යදිඩං කල්්‍ය्या නमिතතා කල්्याා නमिිත सेේතම් भිखවේ भුණपाාටිකකන් ස्यබදझගේ भाව्यස्यති ස्यබද්झंगගේ බहුලි කස्यති කथංच भිखවේ भिක්ु කල්್ලනමිತ සತබොජජගේ भाාවති සತබොජජගේ බहුලි කරති ඉधभক্ষවේ भක්साති සම්බोජජංගම් भाාවත උපේखा සम्බජජංගම් भाාවත විवेක නිस्थතං विරාග නිस्थත නිरोෝධ නිस्තංवසග පරිणाමिंग ඒවංख भखවේ भක් ක्या නමත සබझගේ भाවති ස बझගේ බहුලි करतीති दूති सर සත सरස भखවේ e tamप banggamang e tamप बmitang yaang agang ඒवख भखව भन namboja ganang upපयඒ tamप banggamang e tamप बmitang yaang Yoමनikau Yo niनकार sampanna से भखව भිුණ පාටිකංකන් ස්‍යබොජঙ্গ भाාवि्यති සබොජගේ බহුලි කරිස्यතිති කथංच भිক্ষවේ भुයෝනිස මනසිකාර සම්පන්න සබොජගේ भाාවති සබොජගේ බහුලිකරුති ඉද भිক্ষව भिक्कु सति सम्बोध्यङ्गं भावेति उपेखा सम्भोज्यङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं एवं एवङ्खो भिक्खवे भिक्कुयोनिशो मनसिकारसम्पन्नो कारसम्पन्नो भावेति බෝජගේ බहුලිකतीතිගिලාන සුත ඒවංම සුතං ඒක समයම් भගවා රාජගහවිහරතිවලුවන කලන්දකනवा පේ तेन कोपनसमयेन आयास्मा महाकश्यपो पिप्फलिगुहायं विहरति आबाधिको दुःखितो बाल् किलानत को भगवा सायन्नसमयं पटिसल्ला येनायास्मा महाकश्यपो तेन उपशङ्गमे उपशङ्कमि त्वा पञ्च ते आसने निषेदे නිස्यක भගවා ආයස්මන්ත ම කස්्यපං ඒතદවූutseे ක්చిત කස්्यපે खමනියం ක්చिया පනියం ක්చిදුुखा වදන පටිக்க මන්තිනු අභිக்க මන්తી පටිக்கમසානම් පഞයතිනු අභිக்கમతત නෑම भන්ති කමනියං නෑය පනියන් බාල්ලාමේ දුुක්කාවේදන අභික්කමන්තිනු පටික්க்க මන්ති අභිකමෝසානං ප්ඥා යතිනු පටික්කමති සතිම කසපෙ බझග मया सं भाविता बहुलिकथा अभिन्याय सम्बोधाय निबनाय संवर्तन्ते कतमे सत्यं सति सम्बोध्यं दुःख कश्यपे मया सम्म दक्षतु भावितु अभिज्ञाय सम्बोधाय निब् नाय संवर्तति धम्म विचय सम्बोध्यं गो खो कश्यपे मया सम्म दक्षतु भावितु बहुलिकतु अभिज्ञाय सम्बोधाय निब नाय संवर्तते वीर्य सम्बोध्यं गो कश्यपे माया सम्मदक्खात भावित भावितु बहुलिकातु अभिज्ञाय सम्बोधाय निवानाय संवर्तति प्रीतिसम्बोध्यङ्गु खु कस्पे माया सम्मदक्खात भावित भावितु बहुलिखतु अभिन्नाय सम्बोधाय निबनाय संवर्ति पश्चाद्धि सम्बुध्यं गु खो कस्यपे मया सं दक्षतु भवितु बहुलिखतु सम्बोधाय निबनाय संवर्तति समाधि सम्बुध्यङ्गो कस्यपे मया सम्म दक्षतु भावितु अभिज्ञाय सम्बोधाय निब नाय संवर्तते उपेखा सम्बोध्यङ्गो कस्यपे मया सम्म दु भावितु बहुलिकतु अभिज्ञाय सम्बोधाय निबा संवर्तते इमे खो कश्यपे सत्यभोजङ्गा मया सम्मदः भाविता बहुली कथा अभिज्ञाय सम्बोधाय निबनाय संवर्तन्तीति तग्ग भगव भोजङ्गा तग् सुगत ते इदम भगवा आत्मनो आयास्म महाकश्यपो भगवत भाषिती उठाई चायास्म महाकश्यपो तम्मा आब तथा नोचाया महाकश्यप आबाध अहोसिति දතිය ගිලාන සුත්තන් ඒකං සමයම් භගවා රාජගහි වියරති වේළුවනේ කලන්දකනිවාපේ තින කෝපන සමයන අයස්මමහමොගල්ලානු ගිද්ජකුටේ ප්බතේ වියරති අබාධිකෝ දුुක්खিතුು බාල්ලගිලානු. ... අතख ભगවාસයන්නસमයම් පટිසල්લનવঠিત यન යસમમहाમોගල්ලනોત නुපસංකමી ઉපસංකમිવवा পাnyaતઆසની නිසිදी නිසා्यख ભगवाઆයસમંතમ મોගල්ලනං ඒતદવછે. අ්චිත මොදගල්ලන කමනියන් අ්චපනියන් ප්චිදුुखा වේදන පටික්කමන්තිනු අභිකමන්ති පටිකමෝසානම් ප්ඥායතිනු අභිකමති නෑම भන්ති කමනියන්නය පනියන්. බාල්್ලාමි දුක්කාවේදන අභික්කමන්තිනු පටික්කමන්තිී අභික්කමසානං පഞ්ඥායතිනු පටික්කමූති සතිමේ මොගගල්ලාන බෝජංගාමයා සම්මදක්खाතා භාවිතා බෞලිකතා අභ්ඥාය සම්බෝධයේ. নিබनाय සංවතति කතම ස्यसा सम्බोජंगखොমोගලන මया සමදखा तो भाविত බවලකতो अभिnyaාय සम्බෝධाය নিබनाय සංව्यති upपखा सम्බोජंगखොমොගලන माया सं भावित बहुलिकतौ अभिज्ञाय सम्बोधाय निब्बानाय नाय इमे को मोग्गल्लने सप्तबुज्यङ्गा मया सम्म दाविता बहुलिकथा अभिज्ञाय सम्बोधाय निब नाय संवर्तन्ति तग्ग भगवे भोजङ्गा तग्ग सुगते भोजङ्गा ते इदमवोच भगवा अत्तमनो आयास्म महामोग्गल्ला भगवतो भासितम् अभिनन्दि उट्टाहि चाया स्म महामोग्गल्ला तम्माबधा तथापही नु चायस्मत् महामुग्गलानस्य सोऽबाधो अह सिति ततीयगिला न समयं भगवा राजगहे विहरति वेलुवनि कलन्दकनिवापि तेन समयेन भगवा आबाधिकोति दुःखितो बाल्यकिला न अथ को आयस्मा महाचुन्दो येन भगवा तेन उपशङ्कमी उपशङ्कमित्वा भगवन्तम् अभिवादित्वा एकमन्तानिषेधि एकमन्तषन्नंखो आयस्मन्तं महाच्छुन्दं भगवा एतदवोच पटिभन्तु तं चुन्ध भोजङ्गाति सत्तिमे भन्ते भोजङ्गा भगवता संदक्षता भाविता बहुलिकता अभिज्ञाय सम्बोधाय निबानाय संवर्तन्ति कथमे सत्ये सति सम्बोध्यं गुखभन्ते भगवता सम्मदखतु भावितु बहुलिक अभिज्ञाय सम्बोधाय निबनाय संवर्तते उपेखा सम्बोध्यं गुखभन्ते भगवता सम दक्षत भावितो बहुलिकत अभिज्ञाय सम्बोधाय निबनाय संवर्तते इमे को भन्ते सत्यभोज्यङ्गा भगवता सम्म भाविता बहुलिकता अभिण्याय संबोधाय निब्बानाय संवर्तन्ति ते तघचुंदा तघचुंदा तीदमोचायास्मा महाचुंदो समनुनो सद्ध अहोसी उठ्ठाई चगवाता आबाधा तथा पी नौ चगवत सो आबाधो अहोसिति apa soang Sa मेंभwe Bojangangga भावि ba kata apa apaangga menaya sangguatan katame satte sati sambojanggo upeka sambojanggo कि मे खो भाविता बहुली कथा अपारापारंगमनाय संवर्तंती इदम वोचे सत्ता अपका ते मनुष्यु ये अथायं इतरापजातिरमेवानुधावति ये च खोसं सम्मदक्खाते धम्मे धर्मे धम्मानुवत्तिनो ते जना पारमिशन्ति मच्छुधेयं सुदुत्तरं। अह्नं धम्मं वि हाय सुखं भावेत पण्डितु ओका अनोकम् आगम्यविवेकेऽथ दूरमम् तत्राभिरतिमिच्छेय हि त्वा कामि अकिञ्चन पर्योदपेय अत्तानञ्चित्तक्लेशे हि पण्डितु येषां सम्बोध्यङ्गेषु सु सम्माचित्तं सुभावितम् आदानपटि निःसर्गे अनुपादाय ये रता कीनाश ते लोके परिनिवृता ते ये संके संचि भिखवे सत्य बोझ विराद्ध विराद ते संग हरियो मग्गो दुख खयगामी ये संके संच भिखवे सत भोज्यंगा आराध आराधो ते संग हर मग्गो सम दुख खयगामी खतम सत्य सति संबोझ्यंगेखा संबोझ्यंग ये संख्य संची भिखे इमें सत्योज्यंगा सं अरियो अरो मग्गो संुखा मी ये संख्य सचि भिखे इमें सत्य बोझ्यंग आर आरद्धो सं संग अरियो मग्गो सम्मा दुख खय गामी थी भिक्खवे बुझंगा भाविता बहुली कता आरिया नि का निय तक्र सम्म दुख खयाये खत में सति संभुझो उपेखा संबोझ गो इमे सत्य बोझ भाविता बहुली कथा अर्या निया सम्मा तक्रम्म दुःखयायाति नित्त सत्यमे भिखवे भोजङ्गा भाविता बहुली कथा एकांत निदाय विरागाय निरोधाय उपशमाय अभि संबोध्याय निनाय संवर्तंती कत तति सत् सती संबोझ्यंगेखा संबोझ्यंग इमेख भिखे सत्य बोझ्यंगा भावीता बहुली कता एक निधा विरागाय निरोधाय upපසමය අnyaාය සම්බෝධය නිබ්බානය සංවතතිති ගලාන වක්ගෝ දුතිෝ Tatන पानो द्वे सूर्योपमे गिलाना नापरे तयो अपारमाराद्धोति च अर्यो निविदाय छाति उदायि वा बोधाय सुत्तं। अथ को अन्यतरो भिक्कु येन भगवतेनुपसङ्कमी उपशङ्कमित्वा भगवन्तम् अभिवादेत्वा एकमन्त्रं निषीधि एक खोसो नो खोषो भिक्कु भगवन्तं एतदवोचे भोजङ्गा भोजङ्गातिभन्ते वोचन्ति इत्तावतानुख भन्ते भोज्यङ्गाति उचन्तीति बोधाय सङ्वर्तन्ति ख भिक्ु तस्म भोज्यङ्गाति उचन्ति बोधाय संवर्तन्तीति खु भिक् तस्म भोज्यङ्गाति उच्छन्ति इद भिक् भिक् सति संभोज्यङ्गं भावेति उपेक्षा संभुंगं भावेति विवेक निश्चित विराग निश्चित निरोध निशिता वत्सपरिणामी बोधा संवर्तंती खु भिख तस्मा ती, ती देशना सुत्तं सत्यमे भिक्षवे भोज्यङ्गे देशिसामि तांशुनाथे कतमे च भिक्षवे सत्यभोजङ्गा सति सम्भोजङ्गो उपेखा भिक्खवे इमेखो भिक्षवे सत्यभोजङ्गातिष्ठनसुत्तम् कामरागनीयं भिक्खवे धम्मानं मनस्कारबाहुलिकारा अनुपन्नो चेव कामच्छन्दो उत्पजति उपन्नो च कामच्छन्दो भीयो भावाय वेपुल्लाय संवत्तति व्यापारदट्ठनीयं भिक्खवे मनसिकारबाहुलिकारा अनुपन्नो चैव व्यापाद उत्पद्यति उपन्नो च व्यापाद व्यापादभियो भावाय वैपुल्लाय संवर्तति थीनमिद्धट्टानि अम् भिह्मानं मनसिकारबाहुलिकारा अनुपन्नं चेवीनमिद्धम् उत्पद्यति उपन्नञ्च च थीनमिद्धं भीयो भावाय वेपुल्लाय संवर्तति उद्ध कुक्कुच्चट्टानयं भिक्खवे धम्मानं मनसिकार अनुत्पन्नं चैवेव उद्धच्च कुक्कुच्चं उत्पद्यति उपन्नञ्च च उद्धच्च कुक्कुच्चं भीयो भावाय වේපुල්ලාය සංवाත්्यති विචकिච්චා ठाනියම් भිखවේ දම්මානං මනසිකාර බहුලිකාර අන උපන්නාचेව विචකिච්्චා උපප्यති උපපන්නාचे विචकिච्චා भිය भाවාය වේपुල්ලාය සංवाත්्यति सति सम्बोध्यङ्गट्ठानि यानं भिक्खवे धानं मनसि करबहुलिकारा अनुपन्नो चैव सति सम्बोध्यङ्गो उपजति उत्पन्नो च सति सम्बोध्यङ्गो भावना पारिपूरिं गच्छति उपेखा सम्भोज्यं गट्ठानि भिक्खवे धम्मानं मनसिकार बहुलीकारा अनुपन्नो चैव उपेखा सम्भुज्यङ्गु उपजति उपन्नो च उपेखा सम्भुज्यङ्गो भावना परिपूरिं निसो सुत्तं भिक्खवे मनसि करोत अनुपन्नो चेव कामच्छन्दो उत्पद्यति उपन्नो च कामच्छन्दो भियो भावाय वेपुल्लाय संवर्तते अनुपन्नो चेव व्यापादो उत्पद्यति उपन्नो च व्यापादो भियो भावाय वेपुल्लाय संवर्तते अनुपन्नञ्च थीनमिद्धम् उत्पद्यति उपन्नञ्च थीनमिद्धं भीयो भावाय वेपुल्लाय संवर्तते अनुपन्नञ्च उद्धच कुक्कुचं उत्पद्यति उप्पन्नञ्च उद्धच कुक्कुचं भीयो भावाय वेपुल्लाय संवर्तति अनुपन्ना च विचिकिच्छा उत्पद्यति उपन्ना च विचिकित्सा भीयो भावाय वेपुल्लाय संवर्तति अनुपन्नो च सति सम्भोज्यं गो उपन्नो च सति सम्बोध्यं गो अनुपन्नो च उपेखा सम्बोध्यङ्गो नुपद्यति उत्पन्नो च उपेखा सम्बोध्यङ्गो निरुज्झति योनिषो भिक्षवे मनसि करोतु अनुपन्नो चैव कामः छन्दो नुपद्यति उत्पन्नो च चा कामः छन्दोपहीयति अनुपन्नो चैव व्यापादो नुपद्यति उत्पन्नं च व्यापादोपहीयति अनुपन्नञ्चीनमिद्धं नु पचति उत्पन्नं च थीनमिद्धं पहीयति अनुपन्नं चैव उद्धच चा कुक्कुच्चं नु पचति उत्पन्नं च उद्धच चा कुक्कुचं पहीयति अनुपन्नं च विचिकित्सां नु उत्पन्ना च विचिकिच्छा अनुपन्नोच अनुपन्नो च सति सम्भोजङ्ग उत्पद्यति उप्पन्नो भावना पारिपूरिं गच्छति अनुपन्नो च उपेखा उपन्नोच उत्पद्यति उपन्नो भावना परिपूरिं गच्छतीति अपरिहानिय सूत्तम् भिक्खवे अपरिहानीये धम्मे देशे सामि सुनाथे। में चभिखवेसात्य अपरिहानिया धम्मा या दिधनसात्य बोज्झगा खते मेंसा्य साति सबोज्झंग उपेखा सम्बोजझंग इमेख भिखवे सत्य अपरिहानिया धम्माति यो भिखව म্যयापाටිපदा තන්නखय सංव्यति මगঞන්තම්पाටිපदम भाාවथे कमोचे भिखව मगगो කතमाचे පටिපदा තන්නखय सංव्यति

तह्क्षयाय संवर्तन्तीति इधुदायी भिक् सति सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वस्सर्गपरिणामि विपुलं महग्गतं अप्पमानं अव्यपजङ् अस्य सति सम्भोजङ्गं भावयतु विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं विपुलं महग्गतं अप्पमानं अव्यापजं तन्न पहीयति उपेखा सम्भोजङ्गं विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं गोत्सर्गपरिणामीं विपुलं महग्गतम् अपमानं अव्यपद्यं तस्य उपेखा सम्भोजङ्गं भावयतु विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं गोस्सर्गपरिणामीं विपुलं महग्गतम् अपमानम् अव्यपद्यम् तन्हा पहीयति तन्हाय पहाना कर्मं पहीयति कर्मस्य पहाना दुःखं पहीयति इति खोदायि तह् कर्मखयो कम्मखया दुःखं खयोति निरोधसूत्तम् यो भिक्खवे मार्गो या पटिपद तह्न निरोधाय सङ्वर्तति तं मग्गन्तं पटिपदं भावेत् कतमो भिक्खवे मग्गो गो पटिपदा तह्न निरोधाय सङ्वर्तते यदिदं सत्यभोजङ्गा कतमे सत्य सति सम्भोज्यङ्गो उपेखा सम्भुजङ्ग कथं भाविता च भिक्षवे सत्यभोज्झा कथं बहुली कथा तह्ना निरोधाय संवर्तन्ती इध भिक्खवे भिक्खु सति सम्भोजङ्गं भावेति उपेखा सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितम् निरोधनिश्चितं वत्सर्गपरिणामि एवं भाविताख भिक्खवे सप्तभुजङ्गा एवं बहुलीकता तन्हा निरोधाय संवर्ततीति निेधसूत्तम् निभेध भाग्यङ्गो भिक्खवे मग्गन्देशि स्वामी तन् सुनाथ कतमोच भिक्खवे निभेधभाग्यो मग्गो यदि दं पतमे सत्य सति सम्भोजङ्गो उपेखा सम्बोजङ्गी एवं वृत्ते आयस्मा उदायि भगवन्तङ्गेतदोचे कथं भावितानुको भन्ते सप्तभोज्यङ्गा कथं बहुली कथा निभेधाय संवर्तन्तीति इधुदायि भिक्कु सति सम्भोज्यङ्गं भावेति වික නිසිතං විරග නිසිතන් නිරෝධ නිසිතංගොස්සග्यपाරිणම විපළම්මහගත අපමන අ්‍ය පझङ සෝसाති සබෝජංගම්भाविතනචිතන අනිि බද්ධपබ්බං අප දාළිත පොබබං ලෝහ खाන්දන්නේ බिज්ධති पදාलेති अणि विද্ධपබං අපදාළිතपබං දසखදන්නේ බिजධති पදාलेති අනි वििද්ධपुබ্බං අපපදාළිතपබං मोহা खाන්ধাන්නේ බिज්ධති पදාलेති උपේखा සम्බोජගම්भाාවथी विवेක निषथिितං විරාගනිසිित නිරෝධනීසිතං ගොස්සගග පරිणමං இපළ මගත අපමනං අभ්‍යපජං ස උපේखा සම්බෝජංගම් भाවිতে නචිතේන අනි බද්ධपබ්බං අපදාළිත පබ්බං ලෝභක්හන්දන්නේ බද්ධති පදාලෙති අනි බද්ධपබ්බං අප දාළිත පබ්බං දෝසක් කන්ද නිබिज්ජති පදාලෙथी අනි බද්ධ පුुබ්බං අප දාළිත පුබ්බං මෝහක් කන්ද නිබिज්ජති පදාලෙති ඒවම් භාවිතකෝ උදයි ස්‍යබොද්ජංග ඒවම් බහුලි කතා නිබ්බේධාය සංවත්තන්තිති. एकधर्मसूतम् नाहं भिक्खवे अन्यं एकधम्मं पि समनुपस्सामि ये एवं भाविता कथा संयोजनीयानां धम्मानं पहानाय संवर्तन्ति यथैदं भिक्खवे सत्यभुजङ्गा पतमे सत्ते सति संबुद्धंगो उपेक्षा संबुद्धंगो कथं भाविता च भिक्खवे सत्त बुद्धंगा कथं बाहुली कथा संयोजनियानं धम्मानं पहानाय संवत्तन्ति इध भिक्खवे भिक्खु सति भावेति उपेखा संभुझे विवेक निशिता विरागनशिता निरोध निशिता वो सर्गपरिणामी एवं भाविता ख भिक्खवे सत्य बोझ्जंगा एवं बहुली कथा संयोजनी धम्मन पहानाय संवर्तंती कतमे च भिक्खवे संयोजनीय धम्मा चक्षुं भिक्खवे संयोजनीयो धम्मो इत्तेते उपजन्त्य संयोजनविनिबद्ध अजो साना जिह्वा संयोजनीयो धम्मो इत्तेते उपजन्त्य संयोजन विनिबद्ध अज्जो साना मनोसंयोजनीयो धम्मो यत्थे ते उत्पद्यन्ते संयोजनविनिबद्ध अजोसाना इमे उच्यन्ते भिक्खवे संयोजनीय धम्माति। उदाई उदायिषुत्तम् एकं समयं भगवा सुम्हे विहरति सेतकन्नाम नाम सुम्मानान्निगमो अथ को आयस्मा उदायि येन भगवा ते नुपसङ्गमी एकमन्तान्निसिन्नु खो आयस्मा उदायि भगवन्तं ये तदवोचे अच्छर्यं भन्ते अभूतं भन्ते याव बहु कतञ्च मे भन्ते भगवति पेमञ्च गौरवो च हिरिचोत्तपञ्च अहं हि भन्ते पुे अगारिकभूतो समानो अबहु कतो अहो सिन्धं मेने अबहु कतो सङ्घेन भन्ते भगवति पेमञ्च गौरवञ्च हिरिञ्चत्तपञ्च सम्पशमानो अगारस्म अनगार्यं पब्जिं तस्मै भगवधं मन्देशे सी इति रूपं इति रूपश्च समुदयो इति रूपश्च अर्थगमो इति वेदना इति संज्ञा इति संखार इति विज्ञानं इति विज्ञानस्य समुदयो इति विज्ञानस्य अर्थ गमोति सौख्वाहं भे इमेषु पञ्चसु उपादानखन्धेषु उक्कुज्जावकुज्जं सम्परिवर्तन्तु इदं दुःखन्ति यथा भूतङ्गभञ्ज सिं अयं दुःखसमुदयोति यथा भूतङ्भञ्ज सिंह अयं दुःखनिरोधोति यथा भूतङ्भञ्ज सिंह अयं दुःखनिरोधगामिनि पटिपदाति यथा भूतङ्भञ्ज सिंह धम्मोच मे भन्ते अभिसामितो मग्गो च पटिलद्ध यो मे भावितो कतो। तथा तथा विहरन्तं ततत्ताय उपनिषति यता न जाति भूषितं ब्रह्मचर्यं कथं करणीयं न परं इत्थत्तायातिप जानिसामि सति सम्भोज्यं मे भन्ते पटिलद्धु यो मे भावित बाहुलिकतो तथा तथा विरंतन तथा ताय उपनिषदी यताहं किना जाति वसितं ब्रह्मचारियं पतं करनी यं न परंगिता तायती पञ्चनिष्ठा मी उपेक्षाम्भोज जंगों को मे भंते पाटिलादो यो मे भावितो बाहुलिकतो तथा तथा विरन्तं तथत्थाय उपनिषति यथाहङ्की जाते वसितं ब्रह्मचर्यं करणीयं न परं इत्थत्थायातिप पजानि अयं को मे भन्ते मग्पटिलद्धो यो मे भावितो बहुलि तथा तथा विहरन्तं तत्ताय उपनिषति यथाहङ्खीना वसितं ब्रह्मचर्यं कथं करणीयं न परं इत्थत्ता पजानि सामिति। साधु साधु उदायि एषो हि ते उदायि मग् पटिलद्धो

अत्रुदानङ् बोधाय देशनाठानायोनिसपरिहानिया कयो निरोधो निवेध एकधम् उदायि छाति निवरण कुशलसूत्तम् ये केचि भिक्खवे धम्मा कुशला sabbete कुसल appamada सभ्ये appamada अप्पमादमूलका अप्पमादसमसरणा अप्पमादो तेषां धम्मानम् अग्रमख्यायति अप्पमत्तस्येतं भिक्खवे भिक्खुनो नो पाटिकङ्कं सप्तभोज्यङ्गे भावे सति सप्त बहुली करिष्यति कथञ्च भिक्खवे भिक्खु अपमत्तो सप्तभोजङ्गे भावेति सप्त बहुली करोति इध भिक्खवे भिक्कु सति सम्भोजङ्गं भावेति उपेखा सम्भोज्झङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामि एवं को भिक्खवे भिक्कु अप्पमत्तो सप्त भावेति भुजङ्गे बहुलीकरोतिथि द्वितीयकुशलसूत्रङ्गे केचि भिक्ष वे धम्मा कुशला कुशलभाग्या कुशलपक्षिया शभ्ये ते योनिषो मनसिकारमूलका योनिशो मनसिकारसमसरणोनिशो मनसिकार मनसिकारो ते सन्धम्मानम् अग्मखायति योनिशो मनसिकार सम्पन्नश्चेतं भिक्वे भिक्नो पाटिकङ्खं सत्यभुज्यङ्गे भविष्यति सत्यभोज्यङ्गे बहुलीकरिष्यति कथञ्च भिक्खवे भिक्व योनिषो मनसि कारसम्पन्नो भावेति सप्त भोजङ्गे बहुलीकरोति इध भिक्खवे भिक्खु सति भावेति उपेखा भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामि एवं किक्खवे भिक्कुयोनिशो मनसि कारसम्पन्न सप्तभोज्यङ्गे भावेति सप्त भोज्यङ्गे बहुलीकरोतीति किलेशोत्तम् पञ्चमे भिक्खवे जातरूपस्य उप किले सा ये हि उप किलेशे हि उपकिलिष्ठन् जातरूपं न चैव मुदोति न च कामणियं च पभासरं पभङ्गुचे न च सम्मा उपेति कामाय खतमे कथमे पञ्चे अयोभिक्खवे जातरूपस्य उपकिलेश येन उपकिलेशेन उपकिलिष्ठञ्जातरूपं न चैव मुदोति न च कम्मनियं न च पभःसरं पभङ्गुचे न च सम्मा उपेति कम्माय लोहं भिक्खवे जातरूपस्य उपकिलेशो तिप्भिक्खवे जातरूपस्य उपाकिलेशो सीशम्भिक्खवे जातरूपस्य उपाकिलेशो सज्झुभिक्खवे जातरूपस्य उपकिलेशो येन उपाकिलेशेन उपाकिलिष्ठञ्जातरूपम् न चैव मुदुति न च कामनियन्न च पभःसरं पभङ्गुचे न च सम्मा उपेति कम्माय इमे खो भिखवे पञ्चजातरूपस्य उप ये उपा किले जातरूपं न चैव मुदुः ति न च काम्मनियन्न च पभःसरं पभङ्गुचे च समाති कම්माय ඒवख भिखව पंची में चित्ता सउपकिलेसा यह उपकिले से उप केले ठंचितङ නचेव मुद होतीनच कම්මनियाන්නच भभातरම් भभांगुच न च सम्मा समाधीयति खयाय कतमे पञ्च कामच्छन्दो भिक्खवे चित्तस्य उपकिलेशो येन उपकिलेशेन चित्तं न चैव मुदुहोति न च कमनियं न च भरं भुचे न च सम्मा समाधीयति खयाय व्यापादो भिक्खवे चित्तस्य उपकिलेशो दीनमिद्धं भिक्खवे चित्तस्य उपकिलेषु उद्धच्च कुक्कुच्चं भिक्खवे चित्तस्य उपकिलेशो विचिकित्सा भिक्खवे चित्तस्य उपकिलेश येन उपकिलेशेन उपकिले टञ्चित्तम् न चैव मुदुहोति न च कामनियन्न च पभाःसरं पभङ्गुचे न च सम्मा समाधियति आसवानङ्खयाय इमे कोभिखवे पञ्चचित्तस्य उपाकिले ये हि उपाकिलेशे हि उपाकिलेष्ठञ्चित्तं न चैव मुदुहोति न च कामनीयं न च प्रभाःसरं पभङ्गुचे न च सम्मा समाधियति आशवानङ्ख्या खयायाति अनावरणशुत्तम् सत्यमे भिक्खवे भोजङ्गा अनावरना अनिवरना चेतसो अनुपक्किलेसा भाविता सा भाविता विद्याविमुक्तिफलसा किर्याय संवर्तन्ते पतमे सत् सति संबोज्यङ्गो ख भिक्कवे अनावरणो अनिवरणो चेतसु अनुपकिलेषु भावितो बाहुलिकतो विद्याविमुक्तिफलसा च किर्याय संवर्तते उपेखा संबोज्यं गो ख भिक्कवे अनावरणो अनिवरणो चेतसो अनुपकिलेशो भावितो बाहुलिकतो विद्याविमुक्तिफलसच्चकिर्याय संवर्तते इमेको भिक्खवे सप्तबुद्ध्यङ्ग अनावरण अनिवर्ण चेतसो अनुपकिलेश भाविता बहुलीकता विद्याविमुक्तिफलसच्चकिर्याय संवर्तन्तीति योनिष सुम् अयोनिशो भिह् मनसि करोतो अनुपन्नो चैव कामच्छन्दो उत्पन्नो च कामच्छन्दो भियो भावाय वैफुल्लाय संवर्तति अनुपन्नो चैव व्यापाद उत्पद्यति उत्पन्नो च व्यापादो भियो भावाय वेपुल्लाय संवर्तति अनुपन्नं चैव थीनमिद्धम् उत्पद्यति उत्पन्नं च थीनमिद्धं भियो भावाय वेपुल्लाय सङ्वर्तति अनुपन्नं चैवेव उद्धच्च कुक्कुच्चम् उत्पद्यति उत्पन्नं च उद्धच्च कुक्कुच्चं भियो भावाय वेपुल्लाय सङ्वर्तति अनुपन्ना चैव विचिकित्सा उत्पद्यति उत्पन्ना च भीयो भावाय वेपुल्लाय संवर्तति योनिशोच भिक्खवे मनसि करोतु अनुपन्नो चेव सति सम्बोध्यङ्गो उपन्नोच उत्पन्नो च सति भावना परिपूरिं गच्छति अनुपन्नो उपेखा सम्बोध्यङ्ग उपजति उत्पन्नो च उपेखा सम्बोध्यङ्गो भावना परिपूरिं गच्छति ती बुद्धिसूत्तम् भिक्खवे भोजंग भाविता बहुली कथा बुद्धिया अपरिहाय संतंती कत में सत् सती संबोझेखा संबोध्यंग इमेख भिख वे सत्य बोझ भाविता बहुली कथा बुद्धिया अपरिहानाय संवर्तन्तीति आवरणशुत्तम् पञ्चमे भिक्खवे आवरणानिवरणा चेतस उप किले दुर्बलीकरणा पतमे पञ्चे आमा भिक्खवे आवरणो निवरनु चेतसो उप पञ्ञाय पन्याय दुब्बलि व्यापादो भिक्खवे आवरणो नीवरनु चेतसो उप पञ्ञाय पन्याय दुब्बलि करनुमिद्धं भिक्खवे आवरणं निवर्णं चेतसो उपखिले सङ्गन्यायदुब्बलिकरणं कुद्ध कुक्कुच्छं भिक्खवे आवरणाङ्वर्णं चेतसो उप किले सङ् पन्यायदुब्बलिकरणं विचिकिच्छाभिक्खवे आवरणानिवर्ण चेतसो उप पञ्जायदुब्बलीकरणा इमे कीवे पञ्च आवरणा निवरना चेतसु उपखिले सा दुब्बली दुब्बलीकरणा ती अनिवर्णसूत्तम् यस्मिन् भिक्खवे समये अर्यशावको अट्टिकत्वा कत्वा मनसि कत्वा शब्दचेतसो समन्नं हरित्वा ओहितसोतो धम्मं सुनाति पञ्चस्य निवर्ण तस्मिन् समये न हन्ति सत्यभुज्यङ्ग तस्मिन् समये भावना परिपूरिं गच्छन्ति प्रथम से वरना निवरण समये समय न होते काम छंदन तस्ती व्यापार निवर्ण दीनमिध निवर्ण बुद्ध कुछ निवर्ण विचिकित्सा निवरण तस् न होती इमस्य पञ्चनिवरणं तस्मिन् समये न हुन्ति सतमे सप्तबोज्यङ्ग तस्मिन् समये भावना परिपूरिं गच्छन्ति सति सम्बोध्यङ्ग तस्मिन् समये भावना परिपूरिङ्गच्छति उपेखा सम्बोध्यङ्ग तस्मिन् समये भावना परिपूरिं गच्छति यस्मिन् भिक्षवे समये अर्यसावको अट्टिकात्वा मनसि कत्वा समन्ना हरित्वा ओहितश्रोतो धर्मं सुनाति इमस्य पञ्चमीवर्णं तस्मिन् समये न हन्ति इमे सत्यभोजङ्गा तस्मिन् समये भावना परिपूरिं गच्छन्तीति महारुक्षसूत्तम् सन्ति भिक्खवे महारुक्षा अनुबीजा महाकाया रुक्षा येहि रुक्ख अझरुल्हा ओ भाग्यविभागा विपतिता स्यन्ति पतमे च भिक्खवे महारुक्ख अनुबीजा महाकाया रुक्खाणां अझरुह येहि रुक्ख अझरुल्हा ओ भाग्यविभागा विपतिता स्यन्ति सैयथीदं असत्त्व निग्रोध पिलक्क उदुम्बरो कश्चक कपित्थन इमेको भिक्कवे महारुक्ख अनुबीजा महाकाया रुक्ख अज्झरुह येहि रुक्ख अझरोल्ला ओ भग्गविभग विपतिता सन्ति एवमेव खभिग्खवे इदे काच्य कुलपुत्तो यादिसके कामे ओहाय अगारस्मा अनगार्यं पब्जितो होती सोतादिशके वा कामेहि ततो वा पापिठतरेहि ओ भगविभगो विपतितो सेति पञ्चमे भिक्खवे आवरणा निवरन चेतसो अझारुह पन्याय दुब्बलि करणा कतमे पञ्चे कामच्छन्दो भिक्खवे आवरणो निवरनो चेतसो अझारुह पञ्ञाय दुब्बलि करणो व्यापद भिक्खवे आवरणो निवरनु चेतसो अज्जारुहो. पन्याय दुब्बली करनुमिद्धं भिक्खवे आवरणं वरणं चेतसो अज्जारुहं। पन्याय दुब्बली करनङ् उद्धं भिक्खवे आवरणं वरणं चेतसो अज्जारुहं। पन्याय दुब्बलि करणं विचिकित्सा भिक्खवे आवरणा निवरन चेतसो अझरुहा पन्याय दुब्बलिकरणा इमेखो भिक्खवे पञ्च आवरणा निवरन चेतसो अझरुहा पन्याय दुब्बलिकरणा सत्यमे भिक्खवे भोज्यङ्ग अनावरण अनिवर्ण चेतसो अनझरुः भाविता बाहुली कथा विद्याविमुक्तिफलसच्चकिर्याय संवर्तन्ति पथमे सत् सति संबोध्यङ्ग भिक्खवे अनावरणो अनिवर्ण चेतसो अनझरुः भावितो बाहुलि कतो विद्याविमुक्ति फलसा च कियाय संवर्तती उपेखासम्बुध्यङ्ग भिक्खवे अनावरणो अनिवरणो चेतसो अनझारुः भावितो बहुलीकतो विज्जा विमुत्ति फलसा च कियाय संवर्तती भिक्खवे सत्यभोज्यङ्ग अनावरण अनिवरण चेतसो अनझारुह भाविता विमुक्ति विमुक्तिफलस च क्रियाय संवर्तन्तीतिवरणसूतम् मे भिक्खवे नीवरना अन्धकरण अचखुकरण अज्ञानकरणा पञ्जा निरोधिया विघात पखिया अनिबाण संवर्तनिका पतमे पञ्चे कामच्छन्द निवरणं भिक्खवे अन्धकरणं अचखु करणम्

विभाාतपाखिय अनिබාන सංवातनिक इमेख भिखවේ පंචන වरण අंद කරण अචක් කण අञාන කරण प්ञාनिरोधिया विघාतपाखिया අनिබාන सංवातනිका साति में भिखවේ झगा च करण ஞනකරण पnyaාවुद्ධिया अविගतपाखिया निब्බාන सංව्यका කतेම ස्यसाති सබोझंग भिखෙව च කण जाනකරण পাnyaबुदधि अविගतपाखಯ निब्බාන सංව्यනික upपේකා सम्බෝධග भිखවේ चක් කරण ඥාන කරण පnyaुदධिෝ अවිඝාත පख निබ්බාන සංවතනිको इमेख भිखවේ ත्यබොද्झංග चක් කරण ඥානකරण පnyaාुदධिया अविගාත පखिया निබ්බාන සංවතනිकाති. निवर्नवर्गोचतुर्थो तत्रुदानम् द्वे कुशला किलेशो च अनावरणं च वरना बुद्ध्यावरना निवर्ना महारुक्षनिवरनाति वाति වगग विधासतङ यह केची भिखවේ අतित मधधाනන් समनावा बराह्मनावा तिස්स विधापाजाहिंसु सबते सत्तन्नम बुझ्जंगानम भावितत्त बहुली कतत्त येहि केच भिक्खवे अनागत मध्धानं समनावा ब्राह्मनावा तिस्सो विधा पजहि संते सबते सत्तन्नम बुझ्जंगानं बोज्ञ भावितत्त बहुली कतत्त येहि केच भिक्खवे ඒ तरै समनावा राहमनावा तिश्वविधापाजाहन्ति सभ्यतेसात नभोजझगा नंभाविताता बहुली කतापातमी संसातानाङ साति सम्बोजझග्यउपेखा सम्बोजझंग्य यहहि केची भिखवे, මधधනන් सමනාව ්‍රहමනාව तिवविधा පජहिසු පජहिසන්ति පජහන්ति सते इම සංचසතා නම්බොझග නම් භාविතත්තා බहල කතතාतीचाකව සත प्रञ्जो भिक्खवे चक्रवर्तिश्च पातु भावा सत्तन्नं रत्नानां पातु भावो हूती सतमे संसन्नं चक्रतनस्य पातु भावो हूती हथिरत्नस्य पातु भावो हूती अस्य पातु भावो हूती मणिरत्नस्य पातु भावो होते इत्थिरतनस्य पातु भावो होती गहपतिरत्नस्य पातु भावो होती परिणायकरत्नस्य पातु भावो होते रञ्जो भिक्खवे चक्रवर्ती स पातु भाव इमे संसत्तान्नं रत्नाम् आतु भावो होते तथागतस्स भिक्खवे पातु भावा अरहतो सम्मा सम्बुद्धस्स सत्तन्नं 보ज्जंङ रत्नानाम पातु भावो होते खतमे संसत्तन्नं सति सम्बुज्जंङ रत्नास्स पातु भावो upपखा सබදझගරतන्य පतुभाव होती තथाගත्य भिखවේ පतुभावा අරහत සम्මා සබුදधස්्य इमेසන් සතන්නම්බझගරतनाනම් පාतुभाव होतीती मारත මාरසනපමධදනං भखවේ මගන්දසිसाම තसनाथ පතमෝच भखවේ මාරසනපමධ্যන මग্য යदिදन ස्यබොजझगा පම සथसाතිसम्බोझंग උपේखा සබोझंग අයංख भිखවේ मारसेण प्रमद्दनो मद्गु दुप्पन्यसूत्तम् अथ खो अन्यतरो भिक्व येन भगवतेन पशङ्कमी एकमन्तो खोषो भिक्व भगवन्तं एतदवोचे दुप्पञ्ञो एलमोगो दुप्पञ्ञो एलमोगो तिभन्ते उचचते कित्तवतनख भन्ते दुप्पञ्ञो एलमोगोति उचचतेति सतननख भिक्ख बुज्जंगानं अभावेतत्ता अबहोली कतत्ता दुप्पञ्ञो एलमोगोति उचचते

पञ्जवसुत्तम् पञ्जवा अनिल मोगो पञ्जवा भन्ते उच्यते किखु भन्ते पञ्जवा अनिलमुगोति उच्यते ते सत्तङ्खु भिखु Boanggaamभाविatta katatta pannyawa अलम गතිचfatame sansसाi sambojangangase upखा sambojangangase imwe සख भkus nambojanganggaang भाविttaba katatta අ අනිලමුගෝති වछතිති දලදද සුත්තන් දලද্য දළදදති भන්তে වछති ඉතාාවතනुख भන්তে දළද্যති වචතිති සත්තන්නංख भক্ষু Bojanggaang abawitata abauli katatadhalid du ti ceti Katmean satanaang Sai sammbojanggasse Upkha sambojanggasse Iang ke biku Sa nambojanggaang abawitata abauli katata දළදධෝති ವචචතිති අදලිද්ධ සුත අදලදද අදලදදෝති भන්තේ වච්චති ඉත්තාාවතානुख भන්තේ අදලදදෝති ವච්චතිති සතන්නංख भක ... बझঙ্গන্भाविता বাहुলি කता আදলিদ্যতিউচ্ছতি කমে සसाতাනङसाসাmboझঙ্গ উপেखा सम्mboझঙ্গसे इमेসাංख भক্ষसाতা নাmboझঙ্গ නমभाविता বাहলিকাතා। අද දති ච්චතිති आधච සත आदिචසभිক্ষවේ උදයතු ඒ තම්ප බංගමङ ඒ තම්පෝබ නිමතං යදිදං අරුණගङ ඒව මේවख भिক্ষවේ भිकුණ සතන් නම්බොජ්ජංගානං උප්පදායේ ඒ තම්पुබ්බංගමං ඒ තपुබ්බ නමිත්තං යදිදං කල්್්‍යා නමිත්තතා අල්්‍යා නමිත්ත සේතම් भික්වේ भික්කුණ පාටිකංखං ස्यබොජ්ජගේ भाාවස्यති ස्यබොජ්ජගේ බහුලි කරිස්ස्यති थंच भिखව भिकु भीक्व කල්්‍ය्याන ৃत््यव ස बो्झंगे भावेति सत बोजझंगे බहुලි करती इधभिক্ষවේ भिकुसाति भीक्व सम्बोजझගम भावेति उपेखा सम्बोजझගम भावेति, විකනසිතङ විරාගන සිත නිරෝධන සිත සග পাරිणමङ ඒවංख भক্ষවේ भකු ක්‍යනමත ස्यබොঝගේ भाවත ස्यබොঝගේ බহුලි करতিති අග සුත අජतिකම් भිखවේ අංගतिकाරිवाනnyaං ඒ අංගම්පි සමනु පස්සාමි සතන්නම්බොජझංගනङ උප්පදාය याथैදම් भිख्यවේ යනිසෝ මනසිकाරු යනි මනසිिकारර සම්පන්නසතම් भිखවේ भिकුණ पाාටිකංखං ස्यබොज्ජගේ भावे्यති. ස्यබොझঙ্গ බहුලි কারරි्यති කथංच भिखවේ भकයෝ නිස මනසිकारර සම්පන්න ස्यබझගේে भावेති ස्यබොझঙ্গ බहුලි करती इधभिखවේ भिकुसाති සम्බोजझගම් भावेති, उपेखा संबोध्यङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामि एवं खु भिक्खवे भिक् योनिषो मनसिकारसम्पन्नो सप्तबुज्यङ्गे भावेति सप्तभोज्यङ्गे बहुलीकरोतीति दूති अග සत බहिरම්भිකවේ අගන්antiकाරිवा නnyaං ඒක धම්මම්පි සමනපස්සාම සතන්නම්බझංගනङ උපපදාය याथैदම් भखවේ කල්්‍ය्याනමිතता ක්‍ය्याනමිत्ता සතම් भिखවේ भिकුණ पाठි কাංखा ස्यබොजझঙ্গ भावि्यති ස्यබझගේ බहුල ක्यති කथංच भिखව भकु කල්्याනමৃत्্যु ස्यබොझගේ भाविති ස्यබොझঙ্গে බहුලි करती इध भক্ষවी भिकुसाති සम्බोजझගම් भाविති পේखा සम्බजझගම් भाविත විवेකනසිතං විරාගනසිතන් නිරෝධනිසිතංवස්‍ය পাරිणමिङ ඒවංख भক্ষව भकुকাල්್्याනමৃত্্য ස्यබොජජගේ भाविත ස्यබොජঝගේে බহුලි करতিති චක වತ වග පංचම ත්‍රදධනං විধাाචක්ක වත්තිමානේ දුु ප්ഞ ප්ഞවේ නැचे දලද්ද අදලිදදෝච ආදෙචංගේතේ දසති भोजङ्गवगु आहारशुत्तम् पञ्चान्नं च वो भिक्थवे नीवरणां सप्तान्नञ्च भोजङ्गानां आहारञ्च अनाहारं च देशिस्सामि तं सुनाथे कोच भिक्खवे आहारो अनुपन्नस् वा कामच्छन्दस्य उत्पादाय उत्पन्नस् वा कामाच्छन्दस्य भीयो भावाय वेपुल्लाय अथि भिक्खवे शुभनिमित्तं तत् अयोनिसो मनसि कारबहुलीकारो अयमाहारो अनुपन्नस् वा कामाच्छन्दस् उत्पादाय उत्पन्नस्वा कामाच्छन्दस् भियो भावाय विफुल्लाय कोच भिक्खवे आहारो अनुपन्नस्वा व्यापादस्य उत्पादाय उपन्नस् वा व्यापादस् भीयो भावाय वेपुल्लाय अथ भिक्कवेपटिघनिमि तन् अथ अयो मनसिकार मनसिकारबाहुलीकारो अयमाहारो अनुपन्नस् वा व्यापादश उत्पादाय उत्पन्नस्व वा व्यापादस् भीयो भावाय वेपुल्लाय कोच भिक्खवे आहारो अनुपन्नस्वाथिनमि ढस्य उत्पादाय उत्पन्नस्वाथिन मि भीयो भावाय वेपुल्लाय अथि भिक्खवे अरतितन्दिविजम्भिता भक्तसम्मदो चेतशोलीन तङ् तत् अयोनिशो मनसि अयमाहारो अनुपन्नस्वाथिन मि ढस्य उत्पादाय उत्पन्नस्वाथिन मि द्वस् भीयो भावाय वेपुल्लाय कोच <च्छा> भिक्खवे आहारो अनुपन्नस् वा उदक्ष कुचस्य उत्पादाय उत्पन्नस्व वा उद्ध कुक्कुचस्य भीयो भावाय वैफुल्लाय अथिभिक्कवे चेतसो औपसमो तथ अयो निशो अयमाहारो अनुपन्नस् वा उद्ध कुक्कुचस्य उत्पादाय उपन्नस् को वा उद्धुच भीयो भावाय वेपुल्लाय च भिक्खवे आहारो अनुपन्नाय वा विचिकि उपादाय उपन्नाय वा विचिकित्साय भीयो भावाय वेपुल्लाय अथ भिक्खवे विचकिच्चाठानिया धम्मा तथ अयोनिसो मनसिकार बहुलीकारो अयमाहारो अनुपन्नाय वा विचिकित्साय उपादाय उत्पन्नाय वा विचिकित्साय भीयो भावाय वेपुल्लाय कोच भिक्खवे आहारो अनुपन्नस्य वा सति सम्भोज्यङ्गस्य उपादाये उत्पन्नस्य वा सति सम्भोज्यङ्गस्य भावना पारिपूर्या अथिभिक्षवे सति सम्भोज्यङ्गठनिया धम्मा तथ्यो निशो अयमाहारो अनुपन्नस्य वा सति सम्भोज्यङ्गस्य उत्पादाय उत्पन्नस्य वा सति सम्भोज्यङ्गस्य भावना परिपूर्या कोच भिक्खवे आहारो अनुपन्नस्य वा धर्मविचम्भोज्यङ्गस्य उपादाय උප නස්සවා धම්ම විචය සම්බෝද්ජංගස්्यභාවන පාරිपूරिया අथिभි්‍යවේ කුසලා කුසලා धම්මා සාवाज්‍යාන වज्්‍යා धම්্මා ඊන්පනතා धම්මා කන්නසुක්ක සපටි भाාග धම්මා තත්थයෝනිසු මනසිिකාර බවුලිකාරු. अयमाहारो अनुपन्नस्व वा धर्म विच शम्भोज्यङ्गस्य उत्पादाय उत्पन्नस् वा धम्म विचम्भोज्यङ्गास्य भावना पारिपूर्याच भिक्खवे आहारो अनुपन्नस्य वा वीर्यसम्भोज्यङ्गस्य उत्पन्नस्य वा भावना पारिपूर्या अथिभिक्कवे आरम्भधातु निक्रमधातु पराक्रमधातु तथयोनिशो मनसि अयमाहारो अनुपन्नस्य वा वीर्यसम्भोध्यङ्गस्य उपादाये उपන්න सवाविर्य सबोज्झගस्भावना पाරිपूरिया <laughs> कोचभिखवे आहार अनुපන්න सवापीति सबोज्झග सउපदाय उपන්න सवापीति सबोजझග सभावना पाරිपूरिया अतिभिक्खवे प्रीतिसम्भोज्यङ्गट्ठानिया धम्मा तथ्यो निशो मनसि कारबहुलीकारो अयमाहारो अनुपन्नस्य वा प्रीतिसम्भोज्यङ्गस्य उपादाये उत्पन्नस्य वा प्रीतिसम्भोज्यङ्गस्य भावना पारिपूर्या कोच भिखवे आहारो अनुपन्न सवा पसाधि संबोध्यंग से उपादाय उपन्न सवा पसाधि संबोध्यंग से भावना पारिपुरिया अति भिक्खवे काय पसाधि चित्त पसाधि तथयोनिसो मनसिकार बहुलीकारो अयमा अधिशोजंग से उत्पाद उत्पन्न वस्ोज्यंग से भावना पारिपूरिया आहारो अस वाधि सम्भोजंग से उत्पादय उत्पन्नस्य वा समाधि सम्भोज्यङ्गस्य भावना पारिपूर्या अत्यभिक्कवेशमथनिमित्तम् अव्यगनिमित्तं तथ्यो निशो मनसि कारबहुलीकारो अयमाहारो अनुपन्नस्य वा समाधि सम्भोज्यङ्गस्य उपादाये उपන්න सवा समाधि सबोजझगा सभावना पाරිपूरिया कोचभिखව आहारों अनुपන්න सवा उपेखा सबोजझග सउපदाय उपන්න सवा उपेखा सबोजझगा सभावना पाරිपूरिया अथिभिक्षवे उपेखा सम्भोज्यङ्गठनि धम्मा तथ्यो निशो मनसि कारबाहुलीकारो अयमाहारो अनुपन्नस्य वा उपेखा संभोज्यङ्गस्य उपादाये उत्पन्नस्य वा उपेखा भावना परिपूर्या कोच भिक्खवे अनाहारो अनुपन्नस् वा कामच्छन्दस उत्पादाय उत्पन्नस्वा कामच्छन्दस् भीयो भावाय वे पुलाय अत्भिक्खवे अशुभनिमित्तं तथयोनिशो मनसि कारबाहुलीकारो अयमनाहारो अनुपन्नस् वा कामाच्छन्दस् उत्पादाय उत्पन्नस् वा कामाच्छन्दस् भियो भावाय वेपुलाय कोच भिक्खवे अनाहारो अनुपन्नस् वा व्यापादस् उत्पादाय उपन्नस्वा व्यापादस् भीयो भावाय वैपुल्लाय अत्यभिक्कवित्ता चेतो विमुक्ति तथयोनिशो मनसि कारबाहुलीकारो अयमनाहारो अनुपन्नस्वा व्यापादस् उत्पादाय उत्पन्नस् वा व्यापादस् भियो भावाय वैपुल्लाय कोच भिक्खवे अनाहारो अनुपन्नास्वाथि न मि दस्य उत्पादाय उत्पन्नास्वाथि न भियो भावाय वे, वे पुलाय अथि भिक्खवे आरम्भधातु निकमधातु पराक्रमधातु तथयोनिशो मनसिकार बाहुलीकारो अयमनाहारो अनुपन्नास्वाथि न मि दस उपादाय उपन्नस्वाथि न भीयो भियो भावाय वे कोच भिक्खवे अनाहारो अनुपन्नस् वा उद्ध च उत्पन्नस्स वा उद्ध कुक्वचस् भीयो भावाय वे पुल्लाय अतिभिक्कवे चेतसो उपसमू अर्थयोनिशो अयमनाहारो अनुपन्नस्व वा उद्धच कुक् उपन्नस् वा उद्ध च कुक्कुच भावाय वेपुल्लाय कोच भिक्खवे अनाहारो अनुपन्नाय वा विचिकित्साय उप्पादाय उपन्नाय वा विचिकित्साय भीयो भावाय वेपुल्लाय अथिभिखवे कुसला कुसला धम्मा साजवाज धम्मा हीनपनीता धम्मा सुखसापटि भागधम्मा तथ यो निशो मनसि कारबहुलीकारो अयमनाहारो अनुपन्नाय वा विचिकित्साय उत्पन्नाय वा विचिकित्साय भीयो भावाय विपुल्लाय कोच भिक्खवे अनाहारो अनुपन्नस्य वा सति संभुज्यङ्गस्य उत्पादाय उत्पन्नस्य वा सति भावना पारिपूर्या अथि भिक्खवे ति सबोजजंगठानिया धम्मा ता अමनेसीकार्य बावली करू අමनाहारों अनुपන්න्यवास्ताति सबोजझंग्य उपाधाय उपन स्यवास्ताति सबोजझगा्य भावना पारिपूरिया कोचेभखवी अनाहारो अनुत्पन्नस्य वा धम्म विच सम्भुज्यङ्गस्य उपादाये उत्पन्नस्य वा धम्म विच सम्भुज्यङ्गस्य भावना परिपूर्या अतिभिक्कवे कुशला कुशला धम्मा साजवज धम्म हीनपनीता धम्मा कन्नशुक्कसप्पटिभागधम्मा ත අමනසිකාර බහුලිකාරු අයමනහාරු අනුපන්නස්සවා ධම්ම විචे සම්බෝජ්ජංගස්ස උපාදායේ උප්පන්නස්සවා ධම්ම විචे සම්බෝජ්ජංගස්වභාවන පාරිපूරಯ කෝචභිखවේ अनाहारो अनुपन्नस्य वा वीर्य सम्भोज्यङ्गस्य उपादाय उत्पन्नस्य वा वीर्य भावना पारिपूर्या अथिभि आरम्भधातु निक्रमधातु परक्कमधातु तथ अमनसिकार अयमनाहारो अनुपन्न सवा वीर्य संबोजंग उपादाये उपन्न सवा वीर्य भिक्खवे अनाहारो अनुपन्न उपादाये ංගभाාවनापाාරිपूරिया අথिभිකවේ පීති सम्බ්ජංගठනिया धම්මා ත අමනසි කාරබහුලිකාරු අයමනරු අනුපපන්නස්සවා පීති සබोजජංගසउපාදායේ උප්පන්නස්සවා පීති සम्බोजජංගස්भाාවनापाාරිपूරिया. कोच भिष अनाहारो अपन्नस वाश्चाधि समोझंग से उपादय उत्पन्न वाश्चाधि समोज भावना पारिपूरिया पथि भिखे काय पश्चाधि चितिपाधि तथा मनसीबुलि कार्य आएමनाहार अनපන්න सवापासधि सबोजझगा सउපधाए उपන්න सवापासध सबोजझगा सभावना पाරිपूरिया कोचभिखව अनाहारों अनुපන්න सवा समाधि सबो्झगा सउපधाए උපන්නස්සවා සමාधि සම්බෝ්ජංගස්भाාවनापाාරිपूරिया අথिभිකවේ සමथ නිमिතං අभ්‍යග්‍යञ නිमिිතං තथ අමනසිකාර බවුලිකරු අයමනහාරු අනුපන්නස්සවා සमाधि සබෝජ්ජංගස්ස උප්පාදායේ.

අතිभිखවේ උපේखा සම්බෝජ්ජංගठනिया धම්මා තත් අමනසිකාර බහුලිකාරු අයමනාරු අනුපන්නස්සවා උපේखा සම්බොජ්ජංගස්ස උපපාදාය උප්පන්නස්සවා උපේखा සම්බෝජ්ජංගස් භාවන පාරිपूරियाති. रियाय සत අතखो सබहुला भिක पुබන්න समयන් निवाසवा පतचීवර माදාय सावथिන් පिण්ඩය පविසිंසු අथखते सभකන ඒ අද होසි

उपसक तेह अन्नतिथ्य पारवाजक सद्दी संमोदींसु संोदनीय कथन सारणीयासारिव्वे मंत्र निषिषु एक निषिखोते अन्नतिथ्य पिभाजकोचुंग आउसो गोतमो सावकानं एवं धम्मन्देशेति भिक्खवे भिह्चनिवरणे पहाय चेतसो उपाकिले से पञ्ज्ञाय दुर्बलीकरणे सप्तबुज्यङ्गे यथा भूतं भावेथाति मयम् पिखो आउसो सावकानं एवं धर्मं देशे मेथतुं हि आौष पञ्चनिवर पहाय चेतसो उपकिलेशे पञ्ज्ञाय दुर्बलीकरणे सप्तभोज्यङ्गे यथा भूतं भावेथा ति को विशेषो को अधिपायो किं किङ्नाकरणम् शमनस्य वा गौतमस्य अह्मकं वा यदिदं धम्मदेशनाय वा धम्मदेशनशासनीया वा अनुशासन अथ को तेभिः को तेषां अन्यतिथ्यानां परिभाजकानां भासितं नेव न पठि कोशिन्सु अनभिनन्दित्वा अप्पटिकोषित्वा उत्थायासनपकमिंशु भगवतो सन्ति एतस्य भासितस्वात्तं अजनिष माथे अथ को ते भिक्कुसावथ्यं पिण्डाय चरित्वा पश्चाभत्तं पिण्डपातपटिकन्ता येन भगवतेनुपशङ्कमिंसु उपसंक्रमित्वा भगवन्तम् अभिवादित्वा एकमन्त्रिषे दिंसु एकमन्तान्निषिन्नाखो ते भिक्खु भगवन्तोचुङ् इदमयं भन्ते बुभ्राह्नसमयान्निवासित्वा पत्तचीवरमादाय सावत्तिं पिण्डाय पविसिंह ते सन्नु भन्ते अह्माकङ्गे तदहोषि अतिपगोखो तावसावध्यां पिण्डाय चरितुं यन्नून ये मयं येन परिभाजकानं आरामो तेऽनुपशङ्कमेया माते अतखो खोमयं भन्ते ... Yannyatitthන parබje kanang aमन peangක mim upपangkewaते අannya्यतिथ parබාජ केහි स समममද yang katasrani yang vi saretwa ඒමtanසි ඒමසි को අmeभන්ते ते अन्यतिथ्या परिभाजका एतदवोचं समनो आसो गौतमः शावकान एवं धम्मन्देशेति एथतुं हे भिह्चनिवरणे पहाय चेतसो चेतसोपकिले से दुब्बली दुर्बलीकरणे सत्यभुज्यङ्गे यथा भूतं थाति। मया पिखो आउसो। सावकानं एवं आउसो। एततुं हि पहाय चेतसो उपकिले से उपकिलेशे दुब्बली करने। सत्यभुज्यङ्गे यथा भूतं भावेथा ते इद नो आसु को अधिपायो किं नानाकरणं शमनस्य वा गौतमस्य अह्माकं वा यदिदं धम्मदेशनाय वा धम्मदेशनम् अन। अनुशासनीया वा अनुशासनति अथ मयं भन्ते तेसं अन्यतिथ्यानां परिभाजकानां भाषितं नैव अभिनन्दि न पठि कोशिमः अनभिनन्दित्वा अपठिकोषित्वा भगवतो सन्ति के एतस्य भाषितस्य अर्थं एवं वादिनो भिक्ष्वे अन्यतिथ्या परिभाजका एवमस्वचनीया अतिपनास पर्यायो यं पर्यायम् आगम्य पञ्चमी वरणा दश हन्ति सप्तभुजङ्गा चतुर्दश ते एवं पुट्ठा भिक्ष अन्यतिथ्या परिभाजका न चैव सम्पायिष्यन्ति उत्तरीञ्च विघातम् आपजिष्यन्ति तङ्के यथा तं भिक्खवे अविषयस्मिन् नाहन्तं भिक्खवे पश्यामि सदैव के लोके समारके सब्रह्मके स पजाय सदेव मनुष्याय यो इमे सम्पन्हां व्यय्याकरणेन चित्तं अन्यत्र तथा गतेन वा तथागतसावकेन वा इतो वा पनश्रुत्वा पथमोच भिक्खवे पर्यायोऽयं परियायं आगम्म पञ्च निवरणा दशन्ति यदपि भिक्खवे अजत्तं कामाच्छन्दो तदपि निवरणं यदपि वैद्यकामच्छन्दो तदपि निवर्णं कामच्छन्द निवर्णन्ति इति हिदम् उद्देशं गच्छति तदमिनापेतं पर्यायेण द्वयं होति यदपि भिक्खवे अजत्तं व्यापादो तदपि निवरणं यदपि बहिधा व्यापादो तदपि निवरणं व्यापादनिवरणन्ति इति हिदम् उद्देशं गच्छति අදමना पේतම්पाරियाයන द्वयන් होती यादपि भिखවේ තිනන් අදपि නවරනङ याදपि මද्ධන් අදपि නවරන තිනමද्ධනවරणंति इतिහිध उद්दे සघक्षती අදමිනා पේතම් පරියායේන ද्वයං होती යදපि भිखවේ උද්धච්චන් තදපि නීවරනං යදපිකුකुච්චන් තදපि නීවරනං उදධचචකු कुච්ච නීවරනන්ති इතිදං උද්දෙ සංගक्षති तद्विनापेतं पर्यायेन द्वयं होते यदपि भिक्खवे अधत्तं धम्येषु विचिकित्सा तदपि निवरणं यदपि बहिद्ध धर्म्येषु विचिकित्सा तदपि निवरणम् विचिकित्सा निवर्णन्ति इति हि दङ्गद्देशं तदमिना तद्विनापेतं पर्यायेण द्वयं होति। अयं खो भिक्खवे पर्यायोऽयं पर्यायम् आगम्य पञ्च निवर्णा दशन्ति कतमुच भिक्खवे Pariya yo yang pariya yang agama sate bojangga catut dasa honti ya tapi bikewe ajatan dhamme susati Tadapi pisati sambo janggo ya tapi bahida dhamme susati Tadapi pisati sambo janggo sambo ti iti dang Ude sangga ceti. तदमिनापेतं पर्याये न द्वयं हुती यदपि भिह् अध्यत्तं धर्मेषु पञ्ञाय पविचिनति पविचरति परिवीमांसमापजति तदपि धम्मविचे सम्बोध्यङ् यद्यपि वैद्या धर्मेषु पन्याय पविचिनते पविचरति परिवीमांसमापजति तदपि धर्मविचे सम्बुध्यङ्गो धर्म विचुध्यङ्गोति इति हिदम् उद्देशं गच्छति तदमिनापेतं पर्यायेण द्वयं गोती यदपि भिक्खवे कायिकं विर्यां तदपि वीर्य सम्बोध्यङ्गु तदपि चेतसिकं वीर्यं तदपि वीर्य सम्बोध्यङ्गु वीर्य सम्बोध्यङ्गोति इति इदम् उद्देशं तदमिना पेतं पर्यायेण द्वयं होती। यदपि सवितक्क सविचारा प्रीति तदपि प्रीति पी संबोज्यङ्गो यदपि अवितक् अविचारा प्रीति तदपि प्रीतिसंबोज्यङ्गो प्रीति सम्भोज्यङ्गोति इति हिदं उद्देशं गच्छति तदमिना प्रेतं पर्यायेण द्वयं होति यदपि भिक्खवे कायपाश्चाद्धि तदपि पश्चाद्धि सम्भोज्यङ्गो यदपि चित्तपश्चाद्धि तदपि पश्चाद्धि सम्भोज्यङ्गो पश्चाद्धि सम्भोज्यङ्गोति इति इदम् उद्देशं गच्छति तदमिनापेतं पर्यायेन द्वयं गोती यदपि भिक्खवे सवितक्को सविचारो समाधि तदपि समाधि सम्बोध्यङ्ग यदपि अवितक्को अविचारो समाधि तदपि समाधि सम्बोज्यङ्गो समाधि सम्बोध्यङ्गोति इति हिदं उद्देशं गच्छति तदमिना पेतं पर्यायेन द्वयं गोती यदपि भिक्खवे अज धम्येषु उपेखा तदपि उपेखा सम्बोज्यङ्गु यदपि बहिद्ध धम्येषु उपेखा तदपि उपेखा सम्बोज्यङ्गेखा उपे सम्भोज्यङ्गोति इति हिदम् उद्देशं गच्छति तदमिनापेतं पर्यायेन द्वयं गोति Aang ko bihewe Pariayo yang pariya yang agam sate bojga cattud saat Autang Ateko sambah laku pubanamaang අත්තචීවරමදාය සාාවත්්‍යයම් පිණ්ඩාය පවිසිංසු පරියාය සුත්තන්තේ වන්නි තක්කමු ඒව ඒවං වාදිනු भික්හවේ අ්‍යතිथिया පරිබ්බාජක ඒවමස්සු වචනිය යස්මිං අවසු සමයේ ලීනංචිත්තං होती. कथमे सन् तस्मिन् समये भोजङ्गानं अकालो भावनाय कथमे सन् तस्मिन् समये भोजङ्गानङ्कालो भावनाय यस्मिन् पनांसो समये उद्धतं चित्तङ्गुती कथमे सन् तस्मिन् समये भोजङ्गानं अकालो भावनाय पतमे सन्तस्मिन् समये भुज्यङ्गानं कालो भावनायाति याति एवं पुट्ठा भिक्खवे अन्यतीथया परिभाजका न चैव सम्पायिष्यन्ति उत्तरिञ्च विघातम् आपजिष्यन्ति तङ्के सहेतु यथा तं भिक्खवे अविषयस्मि नाहन्तं भिक्खवे पश्यामि सदेवके लोके समारके सब्रह्मके ससमन् पजाय सदेव सदैवमनुष्याय यो इमे सम्प्यानं वैयाकरणेन चित्तम् आराध्ये अन्यत्र तथागतेन वा तथागतसावकेन वा इवापनसुव यस्मीन भिखवे समयलीनंचिततंग होती आकालो तस्मीन समय पासादििसम्बोजझगा सभावनए आकालो समाधि सबोजझंग सभावनाए अकालो उपेखा भावनाय तङ्कि सहेतु लीनं भिक्खवे चित्त धम्मे दुःसमुत्थापयङ् हुते से यथापि भिक्खवे पुरुषोपरितग्नि उज्जाले तु कामो अस् සෝතත් අල්ලානි ජේවතිනානි පක්खිපෙයේ அල්ලානිච ගෝමයානි පක්खিපෙයේ අල්ලානිච කට්టනි පක්खিපෙයේ උදකවාතංච දදයේ පන්සු කේනච ඕකිරෙයේ भබ්බානුखෝසෝපුुරිසෝ පරිත්ත අගිං උද්ජ ලේතුන්ති नोहेतं भन्ते एवमेव को भिक्खवे यस्मिन् समये चित्तं भवति अकालो तस्मिन् समये पश्चाद्धि सम्भोजङ्गस्य भावनाय अकालो समाधि सम्भोजङ्गस्य भावनाय अकालोपेखा सम्भोजङ्गस्य भावनाय तङ्के सहेतु लीनं भिक्कवे चित्तं तं एते धम्मे दुःसमुत्थापयङ् होति यस्मिञ्च ख भिक्खवे समये लीनं चित्तं होती। कालो तस्मिन् समये धर्मविचय सम्भोजङ्गस्य भावनाय कालो वीर्य वीर्यभोजङ्गस्य भावनाय कालो कालोऽपीतिसम्भोजङ्गस्य भावनाय तङ्किसहेतु लीनं चित्तं भिक् कवे चित्त धर्मेषु समुत्थापयङ्के ते यथापि भिक्खवे पुरिसोपरितङ्गग्निङ्गज्जाले तु कामो अस्थ सुखानि चेवतिनानि पाक्षिपेये सुखानि गोमयानि पाक्षिपेये सुखानि कठानि पाक्षिपेये मुखवाताञ्च ददेये न च पंशुकेन सो भवो नु खोषो पुरुषो परितङ्गग्निङ्गज्ज्वलेतुं भन्ते एवमेव को भिक्खवे यस्मिन् समये कालो तस्मिन् समये धम्मविचे सम्बोध्यङ्गस्य भावनाय कालो वीर्यसम्भोज्झङ्गस्य भावनाय कालोपीतिसम्भोज्झङ्गस्य भावनाय तङ्के सहेतुलीनं भिक् कवे चित्तमेषु समुत्थापयङ् यस्मिन् भिक्कवे समये उद्धतं चित्तं होती अकालो तस्मिन् समये धम्मविचे धर्मविचयसम्भोजङ्गस्य भावनाय अकालो वीर्यसम्भोजङ्गस्य भावनाय अकालो प्रीतिसम्भोजङ्गस्य भावनाय तङ्किसहेतु उद्धतं भिक्गवे चित्तम् ඒේතෙයි ධම්මේදූප සමංගති සය थाපි भිකවේ පරසෝමන්තං අගි කන්දන්නබබාපේතුुකාම අස්ස සෝතත්ත සुක්ඛන ජෙවතිනානි පක්खිපෙයේ සुක්खाන ගෝමයානි පखිපෙයේ සක්खाන ක්ठනි පखිපෙයේ मुखवाताञ्च ददेये न च पांशुकेन ओकिरेये भावो नुखो सो पुरिसो महान्तम् अग्नि खन्दान्निवापेतु नोहे तं भन्ते एवमेव को भिक्खवे यस्मिन् समये चित्तं होति अकालो तस्मिन् समये धम्मविचे धर्मविचयशम्भुजङ्गस्य भावनाय अकालो वीर्यशम्भोजङ्गस्य भावनाय अकालो प्रीतिसम्भोजङ्गस्य भावनाय तङ्किसहेतु उद्धतं भिक्कवे चित्तं तं एते धर्मैः द्वौ समङ्गोति यस्मिन् भिक्खवे समये उद्धतं चित्तं होति कालो तस्मिन् समये पश्चाद्धिसम्भोजङ्गस्य भावनाय कालो समाधिसम्भोज्यङ्गस्य भावनाय कालोपेखा सम्भोजङ्गस्य भावनाय सङ्किसहेतु उद्धतं भिक्खवे चित्तम् तं एते धम्ये सुपसमहोति स यथापि भिक्खवे पुरि सोमहान्तपेतुकाम अस् सो तल्लानि चैव तिनानि पाक्षिपेये अल्लानि चैव गोमयानि पाक्षिपेये अल्ला च कठानि पाक्षिपेये उदकवाचन्त ददेहे पांसुखेन च करय्ये पुरिसो पुरुषो महान्तम् अग्निखन् धन्निवन्ति एवं भन्ते एवमेव भिक्खवे यस्मिन् समये उद्यतं चित्तं होती कालो तस्मिन् समये पशद्धि सम्भोजङ्गस्य भावनाय कालो समाधिसम्भोजङ्गस्य भावनाय कालोपेखा संभजङ्गस्य भावनाय तङ्कि सहेतु उद्धतं भिक्कवे चित्तैः धम्यैः स्वरूपसमङ्गोति තික් පාහම්भික්කවේ සබබත්තිිකං වදාමිති මෙත්ත සුත්තන් ඒකන් සමයම් භගවා කෝලිය සුවියරති අලිද්දවසනන්නාම කෝලියානං නිගමු अथ घो सम्बहुला भिक्कुपुभन् समयान्निवासित्वा पत्तचीवरमादाय हलिदवसनं पिण्डाय प्रविशिन्सु अथ खो ते शं भिक्कूनम् एतद् होसि अतिपगो गो खो वसने पिण्डाय चरितुं। यन्नूनमयं येनयानं परिभाजकानाम् आरामो ते नुपसङ्कमेया माति अथ को ते भिक् को येनथ्यानं परिभाजकानाम् आरामो तेनुपसङ्कमिंसु उपशङ्कमित्वा ते अन्यतिथ्यै परिभाजकैः सद्धिं सम्मोदिन्सु Tamo dani yang katan sarani yang witi saretwa e kemantan dinsu e kemantan nisi kote bhikkhu te anya titia pariba jaka e tade samano aosu. गौतमो शावकानम् एवं धेशेति एतत्तु हि भिह्चनी वर्णे पहाय चेतसो उपकिले से दुब्बली दुर्बलीकरणे मित्ता सागतेन चेतसा एकं दिशं फरित्वा विरर्थे तथा द्वितीयं तथा तथैव तथा चतुर्थी इति उद्धमधोतिर्यन् सभ्यदिशब्दत्ताय शब्दवन्तं लोकं मित्ता सह गतेन चेतसा विपुलेन महागतेन अपमानेन अवेरेण अव्यापज्येन फरित्वा विहृते अरुणा सह गतेन चेत् सा एकं दिशं थादुයන් तथा තයන් तथाचතුुथिන් इति उद्ध මधතිරියන් සබ සताताය සवाang लोෝක करරුණ සහගतेෙන් चතसा විපुलेन මहाගතෙන් अमानिෙන් අवेරෙන් අभ්‍ය පज्यෙන් පරිत्व වरथ. मुदिता सा गतेन चेत् सा एकं दिशं फलित्वा तथा द्वितीयं तथा तथैव तथा चतुर्थी इति उद्धमधु तिर्य सभ्यदिशब्दत्ताय सब्भवन्तं लोकं मुदिता सा गतेन चेत् विपुलेन महागतेन अपमानेन अवेरेन अव्यपाज्येन फरित्वा विहरते उपेखा सा गतेन चेत् सा एकं दिशं फरित्वा विहरथे तथा द्वितीयं तथा ततीयं तथा चतुर्थी इति उद्धमधोतिर्यं सभ्यदिशब्दत्तयशवन्तं लोकम् उपेखा चेतसाविपुलेन विपुलेन महागतेन अपमानेन अवेरेन, अव्यापायेन फरित्वा विरथाति मया आउसो, सावकानं एवं धम्मन्देशे मे एथतु मे पहाय चेतसो उपकिले से पञ्ज्ञाय दुब्बलीकरणी मित्ता सागतेन चेतसा एकं दिशं फरित्वा विहरथे करुणा सागतेन चेतसा मुदिता सागतेन चेतसा उपेखा सागतेन चेतसा एकं दिशं फरित्वा विहरथे था दुතියන්ත था තතියන්ත था චතුुथिං इති ුද්ध මध තිරියන් ස සතතාය සභ වන්තංलोෝකන් උපේखा සාගතන චේත සවිපුुලන මගතන අපමානෙන් අවරෙන් අभ්‍යපජ්්‍යෙන් පරිත්व විරथති इधනු අවස को विशेषो कोऽधिप्राय किं नानाकरणं समनस्य वा गौतमस्य अम्माकं वा यधिदं धम्मदेशानाय वा धम्मदेशनम् अन। अनुशासनीया वा आते को ते भिकुते सं अन्यतित्यानं परिभाज्यकं नम्बासितं निव अभिनंदिन्सु न पटिको सिन्सु अनभिनंदित्वा अपटिको सित्वा उठायासनं पक्केमिंसु भगवतो सांतिके इतस्थ भासितस्थातं आजनिसामति अथ को ते भिक्खु हलिदवसने पिण्डाय चरित्वा पच्छाभत्तं पिण्डपातपटिकान्ता येन भगवत् तेनुपसङ्क्रमिंसु उपशङ्क्रमित्वा भगवन्तम् अभिवादयित्वा एकमन्तान्निषेधिंसु एकमन्तान्निषिण् को ते भिक्खु भगवन्तं एतदवोच इदमयं भन्ते पुभ्रह्नसमयान्निवासित्वा पत्यचीवरमादाय हलिदवसनं पिण्डाय पविसिंह ते सन्नो भन्ते अम्मा के तदहोसि पतिप्रो वसने पिण्डाय चरितुम् यन्न मया येन अन्यतीत्यां परिभाजकान् आरामो तेनुपशङ्कमेया मा ते अथ कोमयं भन्ते येन अन्यतिथ्यानं परिभाजकान् आरामो ते नुपशङ्कमिम् उपसंकमित्वा तैः अन्यतिथ्यैः परिभाजकैः साधिं सम्मोदनीयं सम्मो कथं सारहनीयं वीतिसारयित्वा एकमन्त्रन्निषिधिः एकमन्त्रन्निषिन्निखो अं अम्हे भन्ते ते अन्यतिथ्य परिभाजका एतदवोचुङ् සමනු අවසු කෝතम සාාවකානං ඒවං धම්මන්දේසේथी ඒතතුुම් මේ भිखවේ පංචනීවරන පहाය චේතසो උපක්කිලෙසේ ප්ඥාය दुब්බල කරනෙ මෙත්තා සාගතන චේතසා ඒ අන්දි සම්भाරිත්वा විहරथ අරුණා සහගतेන चේතසා, मुदिता सहगतेन चेतसा उपेखा सहगतेन चेतसा एकं दिशं फरित्वा विहरथे तथा द्वितीयं तथा तृतीयं तथा चतुर्थी इति उद्धिमधो तिरियं सभ्यदिशब्दत्ताय सब्ध सब्भवन्तं लोकम् उपेखा सह गतेन चेतसा विपुलेन महागतेन අපමානෙන් අවරෙන් අभ්‍යපज්්‍යයන පරිवा විරथති මයම්පිख අවසो සාාවකානං ඒවං धම්මන්දසේම ඒතතුुम्හි අවසු පංචනීවරණ පहाය චේතසो උපක්කිලස ප්ඥාය दुब්බලි කරනේ. मित्था सह गतेन चेत् सा एकं दिशं फरित्वा वीरथे करुणा सह मुदिता सह गतेन चेत् सा उपेखा सह चेतसा चेत् सा एका तथा द्वितीयं तथा तृतीयं तथा चतुर्थी इति उद्यमधोतिरियं सभ्यधिसभ्यदत्ताय सब्भवन्तं सब्बवन्तं लोकं उपेक्षा सागतेन चेतसा विपुलेन महागतेन अपमानेन अवेरेण अव्यपाज्येन फलित्वा विरथति इधनुसु को विशेषो को अधिपायो न करणम् समनस्य वा अम्माकं वा यदिदं धम्मदेशनाय वा धम्मदेशनम् अनुशासनीया वा अनुशासनी अथ कोमयं भन्ते तेषां अन्यद्वितीयानां परिभाजकानां भाषितम् අබිනන්දිිම් නපටි කෝසිම්හ අනබිනන්දිත්ව අපටි කෝසි್ව උ්ටායාසන පක්කමිම්හ භගවතෝ සන්තිකේ ඒතස් भाාසිතස් අත්තං ආජ නිසාමතිී ඒවංවාදිනෝ भිखවේ අන්‍යතිතිಯ පරිබ්බාජක ඒවමස්ු වචනිය. कमभावितानाृताचेत विमृ्य किगातिका होती किंपरमा किंपला किंपारिसाना कथमभावितापाना करणाचेत विमृ्य किंगतिका होती किंपरमा किंपला किंपरिயோसाना कथमभाविता पना मुदिता चेत् विमुक्ति किं गतिका होति किं परमा किं फला किं परियोसाना कथं भाविता पनासु उपेखा चेत् विमुत्य किं गतिका होति किं परमा किं फल किं परियोषानाति एवं भिक्खवे अन्यतिथ्या परिभाजका न चैव सम्पायिष्यन्ति उत्तरिञ्च विघातं पजिषन्ति तङ्किसहेतु यथा तं भिक्खवे अविषयस्मि नाहन्तं भिक्खवे पश्यामि सदेवके लोके समारके सब्रह्मके सत्समन् ब्राह्मणि अपजाय सदैव मनुष्याय यो इमे सम्पाञ्नां वैय्याकरणेन चित्तम् आराध्य अन्यत्र तथागतेन वा तथागतसावकेन वा इतो वा पनश्रुत्वा कथं भाविता च भिग्वे मित्ता चेतो विमुक्ति किं गतिका होति किङ् परमा किं फला किं परियोषना इह भिक्खवे भिक्कुमित्ता सा सागतं सति सम्भोज्यङ्गं भावेति मित्ता सागतं गतमुपेखा सम्भोजङ्गं भावेति भावे विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि so sati akang ketia patikule patikule sanyi biere yanti patikule sanyi tata biere ti sati akang keti kind of patikule apatikule sanyi biere yanti apatikule sanyi tata biere ti sati kind of akang keti apatikule cepatikule ပဋိက္ కు လ ਸੰ ၳေဝိဟရေယျံတိပဋိက္ కు လ ਸੰ ၳေတတ်တဝိဟရတိစ చే အာကံခတိပဋိက္ కు လေ च အပဋိက္ కు လေ च အပဋိက္ కు လ ਸੰ ၳေဝိဟရေယျံတိအပဋိက္ కు လ ਸੰ ၳေတတ်တဝိဟရတိစ చే အာကံခတိပဋိက္ కు လေ च အပဋိက္ కు လေ च पाikuaரைपाikuaතथර Saace akan ke setiappatiiku lance paiku lanceद bayang ab wajeवपක satu sampaijaनती पකखතर satu sampaija शुभं वाखोपनविमुखम् उपसम्पाद्य विहरति शुभपरमाहं भिक्खवे मित्ता चेतो विमुक्तिं वदामि भिक्खुनो पञ्जस्य भिक्नुत्तरीं विमुक्तिं अपठितु कथं भाविता च भिक्खवे करुणा चेत विमुक्ति किं गतिकाहोति किं परमा किं फला किं परियोषना इध भिक्खवे भिक् भिक्व करुणा सागतं गतं भावेति करुणा सा गतमुपेखा भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामि သေ so, e ာစัจเจအာက ङ्ख တိအပဋိကူလေပဋိကူလသ ञ्ञ ေဝ e ိရေယံတိပဋိကူလသ ञ्ञ ေတသ္ထဝိရတိစัจเจအာက ङ्ख တိပဋိက e ူလေအပဋိကူလသ ञ्ञ ေဝိရေယံတိအပဋိကူလသ ञ्ञ ေတသ္ထဝိရတိစัจเจအာက ङ्ख တိအပဋိကူလေ च ပဋိကူလေ च ပဋိကူးလစံၨဝိဟရေယံတိပဋိကူးလစံၨတ္ထဝိရတေစစေအာကံကတိပဋိကူးလေစ္အပဋိကူးလေစ္အပဋိကူးလစံၨဝိဟရေယံတိအပဋိကူးလစံၨတ္ထဝိရတေ Sace akan ketiap petiku lance patiku lancet auh bayang Abini wajitwa Upe ke ko wirreian satu sampai jauti Upe ke kotatawirti satu sampaijannu Sabbesowaru peannyanan sama tima Patannyaang atemanaanatesannya na ama sikara. අනন্তෝ ආකාසෝති ආකාසානංචායතනං උපසම්පද්්‍ය වියරති ආකාසානංචායතන පරමාහම් भිකවේ කරුණා චේතෝ විමුත්තිං වදාමී ඉද ප්ඥස්ස भික්කුණු උත්තරින් විමුත්තිං අපටි විද්්‍යතු. कथं भाविता च भिक्खवे मुदिता चेतो विमुक्ति किं गतिकाहोति किं परमा किं फला किं परियोषना इध भिक्खवे भिक् मुदिता सा गतं सति सम्भोज्यङ्गं भावेति मुदिता सा गतमुपेखा भावेति Wiwe ke niangng wirnisita nirodha niangngwusa gepariing So sajaace akan ke setiapap partiikule partiiku lesnyi wiranti Patiku lesnyi ta wirti Saace akan ke setiapapiku lance partiiku lance du bayang abini wajewa. उपेकखो वियरय्यन् सतो जनोति उपेकखो तथवियरति सतो सम्प जानो सब्दशोवापन आकाशानां चायतनं समधिकम् अनन्तं विज्ञानन्ति विज्ञानं चायतनम् उपसम्पाद्य विहरति विज्ञानं चायतनपरमाहं भिक्खवे मुदिता चेत् विमुक्तिं वदामि इध पन्यस्य भिक्नु अपटे विमुक्तिङिविजतु कथं भाविता च भिक्खवे उपेखा चेतो विमुक्ति किं गतिकाहति किं परमा किं फला किं परियोसाना। इद भिक्खवे भिक् उपेखा सह गतं सति सम्भोजङ्गं भावेति उपेखा सह गतम् उपेखा सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि शोषचे आकङ्कते अप्पटिकूले पटिकूलसंज्ञ ပဋိက္ကူလသံဃေတတ်သဝေရတိစစေအာကံခတိပဋိက္ကူလေအပဋိက္ကူလသံဃေဝိဟရေယံတိအပဋိက္ကူလသံဃေတတ်သဝေရတိစစေအာကံခတေအပဋိက္ကူလေ च ပဋိက္ကူလေ च ပဋိက္ကူလသံဃေဝိဟရေယံတိပဋိက္ကူလသံဃေတတ်သဝေရတိ akan खतिपालेच कलेे ku सहरेतितथवरती सace akan खति kuपा ceद bayang अिवाव उपेकखो वियरेयं सतो सम्पजानोति जानोति उपेकखो तथवियरति सतो सम्पजानो वा सम्प जानो सब्दशोवापनविज्ञानञ्चायतनं समतिकम् न द्ञ्चिति अकिञ्चन्यायतनम् उपसम्पाद्य वियरति आकिञ्चन्यायतन परमाहं भिक्खवे उपेखा चेतो विमुक्तिं वदामि इद पञ्जस्य भिक्नु उत्तरीं विमुक्तिं अपटि विजतो सङ्गारवसुत्तम् अथ खो शृङ्गारवो ब्राह्मणो येन भगवते नोपसङ्गमी उपसङ्कमित्वा भगवता साधिं सम्मोदि सम्मोदनीयं कथं सारहनीयं वीतिसारयित्वा एकमन्त्रान्निषीधि एक एकमन्त्रान्निषि नो खो शृङ्गारवो ब्राह्मणो भगवन्तङ्गेतदवोचे को नुखो भोगौतमः हेतुकोपाच्ययो येने कदा दीर्घरात् तं सज्जायकतापि मन्ता न पठिभन्ति पगेव असह्यकता कोपनभोगौतमः हेतुकोपाचयो येने कदा दीर्घरात्त असह्यकतापि मन्ता पठिभन्ति गेव सज्जाय कथयति यस्मिन् खो ब्राह्मण समये कामरागपर्युष्ठितेन चेतसा विहरति कामराग परेतेन उत्पन्नस्य च कामरागस्य निःसरणं यथाभूतं न प्रजानाति अत्थत्थं तस्मिन् समये यथा भूतं जानाति न पश्यति परात्थं तस्मिन् समये यथा भूतं जानाति न पश्यति उभयार्थं तस्मिन् समये यथा भूतं जानाति न पश्यति दीघरत्थं सज्जाय कदापि मन्ता न प्रतिभन्ति पगेव असह्यकता से यथापि ब्राह्मन् उदपत्तो संो लाखाय वा हलिद्या वा नीलाय वा मञ्जिठाय वा तथ चक्षुमा पुरुषो सकं मुखनिमित्तं पच्यवेख्यमानो यथा एवमेव खो ब्राह्मणे यस्मिन् समये कामरागपर्युष्ठितेन चेत् सा विहरति कामरागपरे तेन, तेन उत्पन्नश्च कामरागस्य निःसरणं यथा भूतं न प्रजानाति अथत्थम्पि तस्मिन् समये यथा भूतं न जानाति न पश्यति परत्थम्पि उभयत्थंपि तस्मिन् समये यथा भूतं जानाति न पश्यति दीर्घरात्थन् सज्झायकतापि मन्ता न प्रतिभन्ति पगेव असह्ता पुनश्च परं ब्राह्मणे यस्मिन् समये व्यापादपर्युष्ठितेन चेतसा विरतिव्यापादपरे तेन उत्पन्नस्य च व्यापादस्य निःसरणं यथा भूतं न जानाति अथत्थम्पि तस्मिन् समये यथा भूतं न जानाति न पश्यति परत्थम्पि उभयार्थं पि तस्मिन् समये यथा भूतान् न जानाति न पश्यति दीर्घरात्था सज्जायकतापि मन्ता न प्रतिभन्ति पगेव असज्जायकता से यथापि ब्राह्मण उदपत्तौ अग्निना सन्तत्तो उत्कटितौ उत्सदकजात् तथ चक्षुमा पुरुषो सकं मुखनिमित्तं पश्यवेक्यमानो यथाभूतं न जानेय न पश्ये एवमेव खो ब्राह्मण यस्मिन् समये व्यापादपर्युष्ठितेन चेत् सा विहरति व्यापादपरे उत्पन्नस्य च व्यापादस्य यथा भूतं न प्रजानाति अत्थं पी तस्मिन् समये यथा भूतं न जानाति न पश्यति परत्थम् पी तस्मिन् समये यथा भूतं न जानाति न पश्यति दीर्घरात्तान् सज्जायकता कथापि मन्ता न प्रतिभन्ति पगेव असह्ता पुनश्च परं ब्राह्मणे यस्मिन् समये थीनमिध्य परिुष्ठितेन चेतसा सा विहरति परेतेन। उत्पन्नस्य चिनमिद्धस्य निःसरणं यथा भूतं न जानाति अत्थं पि तस्मिन् समये यथा भूतं न जानाति न पश्यति परात्थम्पि उभयात्थं पि तस्मिन् समये यथा भूतं न जानाति न पश्यति दीर्घरात्थं सज्जाय मन्ता अगेव असाध्यायकता से यथापि सेवाल पनक पर्यो नद्धो तत्थ चक्खुमा पुरिसो सकं मुखनिमित्तं पच्यवेक्यमानो यथाभूतं न जानेयन् पश्ये एवमेव खो ब्राह्मन् यस्मिन् समये थीनमिद्धपर्युठितेन चेत् सा विरति थीनमिद्धपरे तेन थीन उत्पन्नश्च थीनमिद्धश्च निःसरणं यथा भूतं न जानाति अत्थंपि तस्मिन् समये यथा भूतं न जानाति न पश्यति परत्थम्पि उभयात्थमपि तस्मिन् समये यथाभूतान् जानाति न पश्यति दीर्घरात्थान् सज्जायकतापि मन्ता न प्रतिभन्ति पगेव असह्ता पुनश्च परं ब्राह्मण यस्मिन् समये उद्धच कुक्कुच पर्युष्ठितेन चेतसा विहरति उद्धच्च कुक्कुच परे तेन उत्पन्नश्च उद्धच्च कुक्कुचश्च निःसरणं यथा भूतं न जानाति अत्थंपि तस्मिन् समये यथा भूतं न जानाति न पश्यति परत्थम्पि उभयात्थंपि तस्मिन् समये यथा यथाभूतान्नति न पश्यति दीर्घरात्थासतापि मन्ता न प्रटिभन्ति पगेव असज्जायकता से यथापि ब्राह्मण उदपत्तो वा तेरितो चलितो भन्तो ॐमि जातु तथ चखुमापुरिषो सकं मुखनिमित्तं पच्य यथा यथाभूतं न जानेय न पश्ये एवमेव खो ब्राह्मणे यस्मिन् समये उद्धच कुक्कुच पर्युठितेन चेतसा सा विहरति उद्धच्च कुक्कुच परे उत्पन्नस्य च उद्धच्च कुक्कुचस्य निःसरणं यथा भूतं न पजानाति अत्थत्थं पि तस्मिन् समये यथा भूतं न जानाति न पश्यति परात्थं पि उभयात्थं पि तस्मिन् समये यथा भूतं न जानाति न पश्यति दीर्घरात्तान् सज्जायकतापि मन्ता न पठिभन्ति पगेव असह्ता पुनश्च परं ब्राह्मण यस्मिन् समये विचिकित्सा पर्युठितेन चेत् सा विचिकित्सा परे उत्पन्नाय च विचिकित्साय निःसरणं यथा भूतं न प्रजानाति अत्थंपि तस्मिन् समये यथा भूतं न जानाति न पश्यति परात्थं तस्मिन् समये यथा भूतं न जानाति न पश्यति उभयार्थं तस्मिन् समये यथा भूतं न जानाति न पश्यति दीर्घरात्तान्सज्जायकतापि मन्ता न प्रतिभन्ति पगेव असज्जायकता से यथापि ब्राह्मण उदपत्तौ आविलो लुलितो कललीभूतो अन्धकारे निक्षित् तथ चक्षुमा पुरुषो सकं मुखनिमित्तं पश्चमानो यथा भूतं न जानीयन् पश्ये एवमेव खो ब्राह्मणे यस्मिन् समये विचिकित्सा परयुट्टितेन चेतसा विरति विचिकित्सा परे उत्पन्नाय च विचिकित्साय निःसरणं यथा भूतं न प्रजानाति तत्थम्पि तस्मिन् समये यथा भूतं न जानाति न पश्यति परात्थम्पि तस्मिन् समये यथा भूतं न जानाति न पश्यति उभयात्थं तस्मिन् समये यथा भूतां न जानाति न पश्यति दीर्घरात्थं सज्जायकतापि मन्ता न प्रतिभन्ति पगेव असह्यकता अयं खो ब्राह्मणे हे तु अयं पचयो येने कदा दीर्घरात्तं सज्जायकतापि मन्ता न पगेव असह्ता यस्मिन् च खो ब्राह्मणे समयेन न कामराज्ञुष्ठितेन चेत् सा न कामराग परे तेन उत्पन्नश्च कामरागस्य निःसरणं यथा भूतं पजानाति अथत्थं तस्मिन् समये यथा भूतं पजानाति पश्यति परत्थं तस्मिन् समये यथा भूतं पजानाति पश्यति उभयत्थंपि तस्मिन् समये यतः भूतं पजानाति पश्यति दीर्घात्थसायकतापि मन्ता पठिभन्ति पगेव सज्जायकता ते यथापि ब्राह्मणे उदपात्त असन्सट्टो लाखाय वा हलिद्याय नीलाय वा वा तथ चखुमापुरुषो सकं मुखनिमित्तं पच्यवेख्यमानो यथाभूतं जानीय पश्ये एवमेव खो ब्राह्मण यस्मिन् समये न कामरागपर्युठ्यते न चेत् सा विहरति न कामराग परेतेन। उत्पन्नश्च कामरागस्य निःसरणं यथा भूतं पजानाति अत्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति परत्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति उभयत्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति दीर्घात्तस्यायकतापि मन्ता पठिभन्ति पगेव साध्यायकता पुनश्च परं ब्राह्मण यस्मिन् समये न व्यापादपर्युटितेन चेतसा विहरति न व्यापादपरे तेन उत्पन्नस्य च व्यापार शरणं यथा भूतं पजानाति अत्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति परात्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति उभयर्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति दीर्घरात्तसतापि मन्ता पठिभन्ति पगेव सज्जायकता सेयथापि ब्राह्मन् उदपात्तो न अग्निना सन्ततो न उत्कठितो न उत्सदकजातो पगेव साध्यायकथा पुनश्च परं ब्राह्मन् यस्मिन् समये न थिनमिद्ध पर्युष्ठितेन चेत् विरति न थिनमिद्ध परे तेन उत्पन्नश्च थीनमिद्धश्च निःसरणं यथा भूतंपजानाति अत्थंपि तस्मिन् समये यथा भूतं पजानाति पश्यति

उदपत्तो न सेवालपनकपर्यो नद्धो पगेव सज्जायकता कथा पुनश्च परं ब्राह्मण यस्मिन् समये न उद्धच कुक्कुच चेतसा विरति न उद्धच कुक्कुच परे उत्पन्नस्य च उद् कुक्कुचस्य निःसरणं यथा भूतंपजानाति अत्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति परात्थं तस्मिन् समये यथा भूतं पजानाति पश्यति उभयर्थं तस्मिन् समये यथा भूतं पजानाति पश्यति दीर्घरात्तस्याय कथापि मन्ता पठिभन्ति पगेव साध्यायकथा से यथापि ब्राह्मण उदपात्तो न वा तेरितो न चलितो न भन्तु न ऊमि जातो पगेव साध्याय कथा पुनच परं ब्राह्मण यस्मिन् समये न विचिकित्सा पर्युठितेन चेत् सा विरति न विचिकित्सा परे तेन उत्पन्नाय च विचिकित्साय निःसरणं यथा भूतं पजानाति अत्थंपि तस्मिन् समये यथा भूतं पजानाति पश्यति परात्थंपि तस्मिन् समये यथा भूतं पजानाति पश्यति उभयर्थं पि तस्मिन् समये यथा भूतं पजानाति पश्यति दीर्घात्थङ्गञ्झायकतापि मन्ता पठिभन्ति पगेव साध्यायकता से यथापि ब्राह्मण ब्राह्मन् उदपत्तु चो अनाविलो आलोके निक्षित् तथ पुरिसो सकं मुखनिमित्तं पच्य विख्यमानो यथा भूतं जानिये पश्ये एवमेव खो ब्राह्मन् यस्मिन् समये न विचिकित्सा पर्युठितेन चेत् सा विरति न विचिकित्सा परे उत्पन्नाय च विचिकित्साय निःसरणं यथा भूतं पजानाति अत्थं तस्मिन् समये यथा भूतं पजानाति पश्यति परात्थं तस्मिन् समये यथा भूतं पजानाति पश्यति उभयात्थं तस्मिन् समये यथा भूतं पजानाति पश्यति दीर्घरात्तङ्गसाध्याय कथापि मांता पठिभन्ति पगेव साध्याय कता अयं खो ब्राह्मणहेतो अयं येने कदा दीर्घरात्तङ्गय कदापि मांता पठिभन्ति पगेव साध्याय සතිම බ්‍රාහ්මන බොජ්ජග අනාාවරන අනිවරන චේතසු අනුපක්කිලෙසා භාවිතා බවලිකතා වි్්‍යාවිමුති පළසාච්චි කිරියාය සංගත්තන්ති කතමේ ස්‍ය සති සම්බොජ්ජංගखබ්‍රාহ්මණ අනාවරනු අනිවරනු ේතසු අනුපක්කිලෙසු भावितु बाहुलि कतो बीज्याविमुति किरियाय संवर्तन्ति उपेखा सम्बोज्यङ्गो खु ब्राह्मणे अनावरणो अनिवरणो अनुपक्किलेसो अनुपाकिलेषु भावितु बाहुलि कथो विद्याविमुति फलसाच्यकिर्याय संवर्तति इमे खो ब्राह्मणे सत्यभोज्यङ्गा अनावरणा अनीवरणा चेतसो भाविता अनुपाखिले सा किरियाय बहुली तीति एवं उत्ते सङ्गारवो ब्राह्मणो तंगे तदवोचे अभिक्न्तं भोगोतमे अजताज्ञे पानुपेतं शरणं गतन्ती अभयसोत्तम् एकं समयं भगवा गहे विहरति गिर्जकूटे पब्बते। अथ अभयो राजकुमारो येन भगवत्तेन उपशङ्कमी उपशङ्कमित्वा भगवन्तम् अभिवादयित्वा एकमन्तान्निषेधि एकमन्तान्निषि नुखो अभयो राजकुमारो भगवन्तङ्गेतदवोचे पूरणो भन्ते कश्यप एवमाह नातीहेतु नातिपाच्चय अनञनाय අदसनाए अहेतु आप पच्चया अनञාन අदसन होती नाहेतु नातिपा्चय नदसनाए अहेतु आप पच्च ඥनदसन होती थी इध भगवा कि महाती आथि राජ कुमारे हेतु अथिपचयो अञ्जानाय अदर्शनाय सहेतु सप्पच्यया अञ्जानं अदर्शनं होति अत्थिराजकुमार हेतु अत्थिपचयो ज्ञानदर्शनाय सहेतु सप्पचया ज्ञानदर्शनं होति कथमोपनभन्ते हेतु कतमुपचयो अञ्जानाय अदर्शनाय कथं स हेतु सपचय अञ्जानादर्शनं होतीति यस्मिन् को राजकुमारे समये कामरागपर्युट्ठितेन चेतसा विहरति कामरागपरे तेन उत्पन्नस्य च कामरागस्य निःसरणं यथा भूतं न जानाति न पश्यति अयं विखो राजकुमार ये अयं पचयो अञ्जानाय अदर्शनाय एवं सहेतुसप्पथया अज्ञानम् अदर्शनं होति पुनश्च परं राजकुमारे यस्मिन् समये व्यापादपर्युष्ठितेन चेत् सा विहरति व्यापादपरे तेन उत्पन्नस्य च व्यापादस्य निःसरणं यथाभूतं न जानाति न पश्यति अयं विखो राजकुमार हेतु अयं पच्ययो अञ्जानाय अदर्शनाय एवंपि स हेतुसपच्य अञ्जादर्शनं होती। पुनश्च परं राजकुमारे यस्मिन् समये थिनमिद्ध पर्युष्ठितेन चेत् स विरति थीनमिदपरे तेन उपना सचतििन मेंददशनिसरणया था भूतनने जानातीने पासती आयांपिखो राज्य कुमारे हतु आयांपाच्चय अनञनाय अदसनाए एवांपिसाहेतु सबपाचया अनञन अदसनं होती पुचपारंग राज्य कुमारे यस्मिन् समये उद्धच कुक्कुच पर्युष्ठितेन चेत् सा विरति उद्ध कुक्कुच परे तेन उत्पन्नस्य च उद्धच कुक्कुच निःसरणं यथाभूतं न जानाति न पश्यति अयं विखो राजकुमार ये अयं पचयो अज्ञानाय अदर्शनाय एवंपि सहेतु सपत्य अञ्जनङ्गदर्शनङ्गोति पुनश्च परं राजकुमार् यस्मिन् समये विचिकित्सा पर्युष्ठितेन चेत् सा विहरति विचिकित्सा पर्यतेन उत्पन्नाय च विचिकित्साय निःसरणं यथा न जानाति न पशति अयं विखो राजकुमारे हेतु अयं पचयो अञ्जानाय अदर्शनाय एवंस हेतु स पच्य अञ्जानाम् अदर्शनं होति को नामोऽयं भे धर्म पर्यायोति निवर्नामेते राजकुमाराति सुगत तज्ञगतनिवरना एकमेकेन पिखो भन्ते अभिभूतो यथाभूतं न जानेय न पश्येय कोपनवादौ पञ्च निवर्णैः कथमोपनभन्ते हेतु कथमोपचयो ज्ञानदर्शनाय कथं स हेतु सपच्य ज्ञानदर्शनं होति इध राजकुमारे भिक्कु सति सम्भोज्यङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वो सर्गपरिणामि तो सति संबोजंगम भावित चित्तेन यथा भूतं जानाति पश्यति अयम पिखो राजकुमार हेतु अयम पच्चयो ज्ञान दर्शनाय एवं स हेतु सपच्चया ज्ञान दर्शनं होती पुनः परं राजकुमारे भिक् उपेखा शम्भुज्झङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वसर्गपरिणामि सो उपेखा सम्भुज्झङ्गं भावितेन चित्तेन यथाभूतं जानाति पश्यति अयं भिखो राजकुमार ये तु अयं पत्ययो ज्ञानदर्शनाय एवंपि सहेतु सपत्यया ज्ञानदर्शनं होतीति को नामोऽयं भे धर्यायोति भोजङ्गा नामे ते राजकुमाराति तग् भगवभोज्झा तग् सुगतभोजङ्गा एकमेकेन पिखो भन्ते भोजङ्गेन समन्नागतो यथा भूतञ्जानेय्य पशेय कोपनवादौ सत्यै भोजङ्गे हि योऽपि मे भन्ते गिजकूटपाव्रतम् आरोहन्तस्य काय किल मतो चित्त किल मथः सोऽपि मे पटिपशद्धो धोच मे अभिशमितो भोज्यङ्गवागपठम् तत्रुदानम् आहारपर्यायज्ञिमित् तं सङ्गारवेण च अभयोपूजितो पञ्चङ्गिज्यकूटं हि पभ्यते आनापानवगो अट्टिकसूत्रम् अट्ठिकसंज्ञा भिक्खवे भाविता बहुली कथा महाफला होति महान् संसा कथं भाविता च भिक्खवे अट्ठिकसंज्ञा कथं बहुली कथा महाफला होति महान् संसा इद भिक्खवे भिक्व अट्ठिकसंज्ञा सागतं गतं सति सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामी सहगतं गतमुपेक्षा सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामी एवं भाविताख भिक्खवे अट्टिकसंज्ञा एवं बहुली कथा महाफला होति महानि संसति द्वितीय अट्टिकशूत्रम् आठिकसंज्ञाय भिक्खवे भाविताय बहुली कथाय द्विन्नं फलानाम् अन्यतरं फलं पाटिकङ्कं दिट्ठेव धम्मे अन्या सति वा उपाधिशेषे अनागमिता कथं भाविताय च ख खभिक्खवे अट्टिकसंज्ञाय कथं बहुली बहुलिकथाय द्विन्नं फलानाम् अन्यतरं फलं पाटिकङ्कं दिट्ठेव धम्मे अन्या सतिवा वा उपाधिशेषे अनगमिता इह भिक्खवे भिक्कु अट्ठिकसंज्ञासः गतं सति सम्भुज्झङ्गं भवेति अट्ठिकसंज्ञासः गतम् उपेखा सम्भुजङ्गं भवेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि एवं भाविताय खभिक्वे अट्टिकसंज्ञाय एवं बहुलीकथाय भिन्नं फलानाम् अन्यतरं फलं पाटिकङ्खं दिट्ठेव धम्मे अन्या अनागामिताति वा उपाधिशेषे अनागमिता सति अट्टिकसूत्रम् अट्ठिकसंज्ञाभिक्षवे भाविता बहुली कथा महतो अर्थाय संवर्तते आथंभाविता भिखवेේ आठिकसाannya कथम बाहुले කता महात्ो අथाय सංवा्यति इधभिखවේ भिकु අठिकसाञ सहगतं साति सम्बोज झंගम भावेथी आठिकसाannya सहगतं उपेखा सम्भोज झंගम भावेती, විवेක नि्यතङ विराගनि्यता निरोෝध नि्यතං वසග पाරිणමिंग ඒवाම් भाविता खभिखවේ අठකसाඥ ඒවාම් බहුලිකතා මहात्ो අත්थय සංවතतिथीचातुथ අठिकसතङ अट्ठिकसंज्ञा भिक्खवे भाविता बहुली कता महतो योगक्षेमाय संवर्तते कथं भाविता च भिक्खवे अट्ठिकसंज्ञा कथं कता महतो योगक्षे माय संवर्तते इद भिक्खवे भिक्कु अट्टिकसंज्ञा सा गतं सति सम्भोज्यङ्गं भावेति अट्टिकसंज्ञा सहगतमुपेखा सम्बोध्यङ्गं भवेति निरोध विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि एवं भाविताखभिखवे अट्टिकसंज्ञा एवं बहुलिकता महतो योगक्षेमाय संवर्ततीति पञ्चमट्ठिकसूत्तङ् अट्टिकसंज्ञा भिक्खवे भाविता बहुली कथा महतो संवे काय संवर्तते कथं भाविता च ख भिक्खवे अट्ठिकसंज्ञा कथं बहुलिकथा महतो संवेगाय संवर्तते इद भिक्खवे भिक्व अट्ठिकसंज्ञा सहगतं सति सम्भोजङ्गं भावेति अट्टिकसंज्ञा सहगतमुपेखा सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामी एवं भाविताखभिखवे अट्टिकसंज्ञा एवं बहुली कथा महतो संवेकाय संवर्ततीति षट्ठिकसूत्रम् अट्ठिकसंज्ञा भिक्खवे भाविता बहुले कथा महतो भासु विहाराय संवर्तते कथं भाविता च ख भिक्खवे अट्ठिकसंज्ञा कथं बाहुले कथा महतो फासुविहाराय संवर्तते इध भिक्खवे भिक्क अट्ठिकसंज्ञासहगतं सति सम्भोजङ्गं भावेत् अट्ठिकसंज्ञासहगतमुपेखा सम्भोजङ्गं भावेत् विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं उत्सर्गपरिणामि एवं भाविताख भिक्खवे අ්ටිකසඥ ඒවම් බහුලි කතා මහතුෝ පාසුවිහාරාය සංවත්තතිති පලවකසුත්තාන පලවකසඥා भික්खවේ සංවත්තතිති විනිලක සුත්තානී විනිලක සඥා भිক্ষවේ සංවත්තතිති විච්චिද්ධක සුත්තානී विචितදකसඥ भිखවේ සංවතතිති බදधमाතක සුत्තාनी බදधु माතකसाඥ भිखවේ සංවතतीथी तात्तानीता भক্ষව සවතতিති කणत्तानी পাරण भক্ষව aniiti kukha उपखा भखව सवततीती आनापानसा सतानी आनापानसा भखව <Sessas> <tangvattheti thii> pangodanang <anapanevaggo sattema> <tasudhanan> पुलव अट्टिपुलव विनीलविचिद् कोद्धुमातका मेत्ता करुणामुदितोपेखानापानेन निरोध निरोधवागो असुभसुत्तानी asubhasanya bhikkhave sangvatte titi marana Maranasanya marana sanya bhikkhave titi आहारेटिक्तानि आहारे पटिकुलसंज्ञाभिवतीति आहारे शब्दलोके अनभिरत सुत्थानि ල के අනविරतसाඥ भिखව सංवाततिति අनिच සत्तानी අनिचसाඥ भिखව सංवाततिति අනිचे දුुख සුත්තාන අනිचे දුुखසඥ भිखවේ සංවත්තතිති දුुखෙ අනත්ත සුතානි दुखे අනත सannya भिखවේ सංවततीतीनतानी पनसannya भिखවේ सවततीती विरागसुत्तानी विरागसंज्ञा भिक्खवे संवत्यतिथि निरोधशुत्थम् निरोधसंज्ञा भिक्खवे भाविता बहुलि कथा महाफला होति महान् कथं भाविता च भिक्खवे निरोधसंज्ञा कथं बाहुलि कथा महाफला होति महान् संसार इद भिक्खवे भिक्कु निरोधसंज्ञा सागतं गतं सति सम्भोजङ्गं भावेति ... නිरोධsannya සහගතංgu पේखा සम्බජංගම් भाविති विवेකනිಿಸතං विරාගනිಿಸත, නිरोෝධ නිಿಸතංವසග पाරිणමिङ ඒවම් भाविත खොभිखවේ නිरोධසannya ඒවම් බවලಿ කතා මහపල होෝති මहाනිසංसाತ. दෘතිය නිරෝධ සුත්තන් නිරෝධ සඥාය භික්හවේ භාවිතාය බෞුලි කතායදදින්නම් පලානං අ්්‍යතරම් පළම්පාටිකංखන් දිට්ठෙවදම්ම අඥා සතිවා උපාදිසේසේ අනාගාමිතා. कथं भाविताय भिक्खवे निरोधसंज्ञाय कथं बौलिकथाय भिन्नं फलानाम् अन्यतरं फलं पाटिकङ्कं दिट्ठेव धम्मे अन्या सति वा उपाधिशेषे अनागामिता इह भिक्खवे भिक्कुनिरोधसंज्ञा सः गतं सति सम्भोजङ्गं भावेति। निरोधसंज्ञासागतमुपेक्षा सम्भुज्यङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वोत्सर्गपरिणामि एवं भाविताय खुभि निरोधसंज्ञाय एवं बहुलीकथाय द्विन्नं फलानाम् अन्यतरं फलं पाटिकङ्खम् දිිටठවැදම්ම අඥා සතිවා උපාදිසේසේ අනාගාමිතාති තතිය නිරෝධ සොත්තං නිරෝධ සඥා भිক্ষවේ භාවිතා බහුලි කතා මහතො අත්හය සංවතති कथं भाविता च भिक्खवे निरोधसंज्ञा कथं बौलिकथा महतोऽत्थाय संवर्तते इद भिक्खवे भिक्कु निरोधसंज्ञा सह गतं सति सम्भोजङ्गं भावति निरोधसंज्ञा सः गतमुपेखा सम्भोजङ्गं भावे विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वसर्गपरिणामि एवं भाविता भिक्खवे निरोधसंज्ञा एवं बहुली कथा महतोत्थाय संवत्तीति चतुर्थनिरोधसूत्रम् निरोधसंज्ञा भिक्खवे भाविता कथा महतो योगक्षेमाय संवर्तति कथं भाविता च भिक्खवे निरोधसंज्ञा कथं कथा महतो योगक्षेमाय संवर्तति इद भिक्खवे भिक्कु निरोधसंज्ञा सह सति सम्भोज्यङ्गं भावेति නිරෝධ සඥා සගතං පේखा සම්බොජ් ජංගම්භාවේති විවේකනිසිතං විරාගනිසිතන් නිරෝධනනිසිතං ොත්සගග පරිणමින් ඒවම් භාවිතखभික්खවේ නිරෝධ සඥ ඒවම් බෞුලි කතා මහතෝයෝගක්හේමය සංවත්තතිති पचම निरोध සत निरोधसाannya भिखවේ भाාविता බවල කතා म सංवे गाය සංව्यති කතंभाविताचभिखව निरोधsannya කත බවල කතා म सංवे गाය सංව्यති इद भिक्खवे भिक्कु निरोधसंज्ञासः गतं सति शम्भोज्झङ्गं भावेति निरोधसंज्ञासः गतम् उपेखा शम्भोज्झङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्गपरिणामि एवं भाविताख भिक्खवे निरोधsannya ඒवाම්බවල කतामा तो सංवेकाय सංवात्यतितिचाठ निरोधसत्त निरोध सඥ भिखව भाविता बाहुलीकथा महतो विहाराय संवर्तते कथं भाविता च भिक्खवे निरोधसंज्ञा कथं कथा महतो विहाराय संवर्तते इद भिक्खवे भिक्कु निरोधसंज्ञासा गतं सति शम्भोजङ्गं भवेति निरोधसंज्ञासा गतम् उपेखा शम्भुजङ्गं भवेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वत्सर्ग परिणामि भिक्खवे निरोधसंज्ञा एवं बहुली कथं महतो भासु विहाराय संवर्ततीति निरोधभागोऽ तत्रोदानम् अशुभमरणाहारपटिकूलानभिरता भिरता च दुःखा न विराग निरोधे नाति गङ्गा पेयालो गंगा दिसुत्तानी यथापि भिक्खवे गङ्गा नदी प्राचीन निम्ना पोना प्राचीन पभारा एवमेव खु भिक्खवे भिक्कु सप्त भुजङ्गे भावन्तु सप्त भुजङ्गे बहुलीकरोतु निब्बा न निनो होति निब्बा न पोनो निब्न पभारु कथं भिक्खवे भिक्कु सत्य भोजङ्गे भावन्तु सत्य भोजङ्गे बहुलीकरोतु निब्बा न निन्नोति निब्बा न पोनो निब्बा न पभरु इद भिक्खवे भिक्कु सति सम्भोज्यङ्गं भावेति उपेखा सम्भोजङ्गं भावेति विवेकनिश्चितं विरागनिश्चितं निरोधनिश्चितं वसर्गपरिणामि एवं कु भिक्खवे भिक्कु सप्तभोजङ्गे भावन्तु सप्त भोज्यङ्गे बहुलीकरोतु निबाणनिबान् निबाण पभारोति द्वादश सुनि वित्तरे तब्बनी गङ्गा पेय्यालो नवमुत्रुदानम् च निन्ना च च निन्ना समुद्धतो एवे द्वेव द्वादश हुन्ते वाग्गो तेन पौचतीति अपमादवाग्गो तथागतादिसोत्तानि यावताभि भिक्खवे सत्त अपदावा दिपदावा चतुपदावा बहुपदावा वा बहुपदा वा बाहुलीकरोति थी पूज्यङ्गवशेन दशसूतन्तानि අපමද වග දසමු තදධන තथाගතම්පදංකුටමලන්සාरेන වසිතන් රजाචන්දිीමसුरिया चेවथ න දසමම්පදන්ති ग् बलादिसुत्तानि स यथापि भिक्खवे ये केचित् बलकरणीया कामन्ता कार्यन्ति बहुली करोतीति भोज्यङ्गवशेन द्वादशसुत्तन्ताविद्धरे तब् बलकरणीयवग एकादश तत्रुदानम् बलम्बीजा गोचर कुम्भेन सुखेन आकाशेन च द्वे मेघा न वा आगन्तुका न दितिष नादिसुत्तानि इमा भिक्खवे एसना न कथमातिषु कामेसना भवेसना ब्रह्मचर्येसना भावे तब्ो ति एसना एषना वाग्व्यत्थरे एष न वाग्ोद्वादशमुत्रुदानम् एष आशवो भवो च दुःखता तिस्तु कीलं निघो च वेदना तन्नाति ते दशाति ओघवाग् ओघाधिसुतानि चारो मे भिक्वे ओघ कत मे चारो कामोऽघो भावो गो, गो, गो। भावे मग् संयुक्तस्य ओघवाग्गो वित्थरे तब् ओघवाग्गो तेलसम् तत्रुदानम् ओघो योग उपादानं गन्तो अनुशयेन च कामगुणानि वर्णखन्धा औरुद्धं भग्याति पुन गङ्गा पेयालु गङ्गादिसुक्तानि रागविनय अमतो गदनिब्बाणनिन्नादिवसेन वित्थारे ताब्बाणी पुन गङ्गा पेय्यालोचोदसमु तत्रोदानम् च प्राचीनतो निन्ना च निन्ना समुद्रतो एते द्वे द्वादशवन्ति वाग्यो तेन पौचतीति पुनपमादवाग्गो तथागतादिशो රාගවින අදිිවසේන විත්තාරේ තබ්බානී පන අප මාද වග්ගෝ පන්නරසම තචද්ධානන් සाගතම්පදංකුටමුලන්सारेන වසිතන් රजा canන්dhiමसුරయचे වतेන දසමම්පදති पන බලකරණිය වगගෝ බලාදි සතන रागविनयादिवसेन वित्थरे ताब् पुनबलकरणीयवाग्गो सोलसमू तत्रोदानम् बलम्बीजञ्च नागोचरखं कुम्भेन सुखेन आकाशेन द्वे मेघना वा आगन्तुका नदीति पुन एष රාගවින අදිි වසන විත්තාරය තබ්බානී පන ඒසන වග්ගෝ සතරසමෝ තෘද්ධානන් एष विधा आसव भवो च दुःखता तिस्व कीलं मलञ्च निघो च वेदना तन्नाति ते दशाति पुन ओघवाग्घादिषु तानि प्राग्विनयादिवसेन वित्थारे तब्बानि पुन ओघवागोऽ रसम् तत्रुद्धानं। ओघो योग उपादानं अनुसयेन च कामगुणानि वर्णखन्ध औरुद्धं भाग्याति भुज्यङ्गसंयुक्तं समर्थङ् तत्र वाग्दानम् पब्बतो गिलानुदायिनीवरनो चक्रवर्ती भोजङ्गोचानापानो च निरोधगङ्गा पेयाला अपमादो बलकरणीयो एष नो घ पुनादिः गांगा पेयाल आदीः पांचाहट्ठारा